रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः। सर्वेभ्यः अपि प्रणमाः। अस्माकं सर्वेषामपि अत्यन्तम् आनन्दातिशयस्य अयं कालः। यतोहि अयोध्यायां रामजन्मक्षेत्रे एव पुनः राममन्दिरस्य निर्माणं सुसम्पन्नम् अचिरात् लोकाय समर्पयिष्यते। वयम् अद्य सङ्क्रमणदिने स्मः। सङ्क्रान्तिः इयम् अत्यन्तं विशिष्टामेव काञ्चित् क्रान्तिं लोके जनयति इति निश्चप्रचम् अस्माभिः सर्वैः अपि अवगम्यते। आहत्य अस्माकम् अभिमानस्य इदं कारणं 500 वर्षाणि निरन्तरं यावत् यः सङ्घर्षः सम्पन्नः निरन्तरं यावत् ये सङ्घर्षाः आसन् तान् सर्वान् अपि सङ्घर्षान् सम्मुखीकृत्य प्रतिरुध्य पुनः विजयञ्च समवाप्य अयोध्या पुनरपि अयोध्यैव सम्पन्ना। तस्याम् अयोध्यायां महोज्ज्वलः अयं कालः, महोत्सवस्य अयं कालः साम्प्रतं वर्तते। तेन कारणेन सम्पूर्णदेशे विश्वे च कोटिशः कार्यक्रमाः रामभक्तानां प्रवर्तमानाः सन्ति। तदङ्गत्वेन बेङ्गळूरुमहानगरे अपि निरन्तरं मासद्वयं यावत् सम्पूर्णवाल्मीकिरामायणपारायणकार्यक्रमः सुसम्पन्नः। तत्र संस्कृतभारत्याः नेतृत्वे स च कार्यक्रमः सम्पन्नः। संस्कृतभारत्याः विद्वत्परिषदः गृहे गृहे रामायणमिति कश्चन प्रकल्पः, तस्य प्रकल्पस्य बहुधा कार्याणि रामायणकेन्द्रितकार्याणि सुसम्पन्नानि। तत्र इदमपि कार्यम् अभियानकार्यमपि अन्यतमत्वेन अस्माभिः गृहीतमासीत्। इदानीं तस्य सम्पन्नपारायणानां सर्वेषामपि इतोपि बोधसौकर्यदृष्ट्या अस्माभिः एकं किञ्चित् व्याख्यानं समायोज्यते। एवं प्रतिकाण्डमपि व्याख्यानानि समायोज्य वयं व्याख्यानमालामेव कर्तुम् अभिलषामः। तादृशम् इदं व्याख्यानं इयं तादृशी व्याख्यानमाला देशस्तरे सर्वैः अपि प्राप्यतामिति वयम् आशास्महे। वस्तुतः रामायणं तत्त्वानां तवनिधिः श्रीरामचन्द्रस्य गुणानां शेवधिः श्रीमद् रामायणं। तादृशस्य रामायणस्य व्याख्यानश्रवणं वस्तुतः भाग्यवशादेव अस्माभिः प्राप्यते। तथा इदानीमेव अद्य अस्माभिः बालकाण्डस्य व्याख्यानं श्रोष्यते। सुदिने सङ्क्रमणदिने इदं व्याख्यानम् अस्माभिः श्रोष्यते इति वयं सर्वेपि अत्यन्तम् आनन्देन अन्विताः एव स्याम। व्याख्यातुम् अद्य समुपस्थितः कश्चन महाशयः, तस्य नाम डॉक्टर रमेश शिश्ला इति महोदयः। स तावत् विज्ञानी, औषधक्षेत्रे अत्यन्तं प्रथितनाम। मड्रास् IIT इति अत्यन्तं प्रतिष्ठितायां संस्थायां सः डॉक्टर ऑफ फिलॉसफी इति उपाधिमपि प्राप्तवान्। एवं तस्य वैशिष्ट्यम् इत्युक्ते थिङ्क् मालिक्युलर् टेक्नालजीस् इति संस्थायाः सः फौण्डर् अपि अस्ति। स्वयं विज्ञानी। बहुभ्यः वर्षेभ्यः कदाचित् दशकद्वयात् सः महाशयः औषधविज्ञाने अत्यन्तं पाण्डितीम् आवहति। बहुधा विशेषतः संशोधनानि तदीयानि एव सन्ति। सः महाशयः वेदेषु अध्ययनं विशेषतः विदधाति। तत् क्षेत्रमस्य अध्ययनक्षेत्रमपि अस्ति। इतोपि श्रीमान् रमेशमहोदयः बहुभ्यः वर्षेभ्यः श्रीमद्वाल्मीकिरामायणस्य अध्ययनं कुर्वाणः अस्ति। एतावता 24 वारं सः श्रीमद्वाल्मीकिरामायणं पूर्णतः समधीत्य इदानीं सः सद्यः एव काशीनगरे साम्राज्यपट्टाभिषेकमपि समर्पितवान्। तदग्रे इदानीं पारायणानि सः कुर्वन् अस्ति। तत्तादृशः महाशयः समग्रवाल्मीकिरामायणस्य आङ्ग्लभाषानुवादमपि कुर्वाणः। सद्यः सुन्दरकाण्डान्तं यावत् ग्रन्थस्य अनुवादं सम्पादितवान् इति विशेषः। सः महाशयः साम्प्रतमत्र उपस्थितः अस्ति। तम् अत्यन्तं श्रद्धया वयं प्रार्थयामहे बालकाण्डं व्याख्यातुम्। हरि ओम श्री गुरुभ्यो नमः। हरि ओम।
वागीशाद्यासु मनसः सर्वार्थानामुपक्रमे तन्नत्वा कृतकृत्या स्युस्तन्नमामि गजाननम् गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः दोर्भिर्युक्ता चतुर्भिस्फटिकमणिमयीमक्षमालां दधाना हस्तेनेकेन पद्मं स्थितमपि च शुकं पुस्तकं चापरेण भासा कुन्देन्दुशङ्खस्फटिकमणिनिभा भासमाना समाना सा मे वाग्देवतेयं निवसतु वदने सर्वदा सुप्रसन्ना भुजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविता शाखां वन्दे वाल्मीकिकोकिलम् यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् वैदेही सहितं सुरद्रुमतले हैमे महामण्डपे मध्ये पुष्पकमासने मणिमये वीरासने संस्थितम् अग्रे वाचयति प्रभञ्जनसुते तत्त्वं मुनिभ्यः परम् व्याख्यान्तं भरतादिभिः परिवृतं रामं भजे श्यामलम् रामं रामानुजं सीतां भरतं भरतानुजं सुग्रीवं वायुसूनुं च प्रणमामि पुनः पुनः वेदवेद्ये परे पुंसि जाते दशरथात्मजे वेदः प्राचेतसादासीत् साक्षात् रामायणात्मना श्रीगुरुभ्यो नमः हरिः ओम् सर्वप्रथमं उमामहेश्वरमहोदयाय संस्कृतिभारतीं प्रति मम विशेषज्ञता अहं कृतज्ञतां व्याहरामि इदम् अयम् अवकाशः श्रीरामस्य कृपया मया प्राप्तः अतः अहं पुनश्च मम धन्यवादाः व्याहरामि सर्वेभ्यः श्रोतृभ्यः दर्शकेभ्यः उत्तरायणपुण्यकालस्य सङ्क्रान्तिमहोत्सवस्य भूयो भूयो शुभाशयाः अहं व्याहर्तुमिच्छामि अस्मिन् उत्तरायणपुण्यकाले भवतां सर्वेषां भूयांसि श्रेयांसि भवन्तु इति अहं सश्रद्धं जानकीजानिं प्रार्थये निश्चयेन उत्तरायणपुण्यकालस्य शुभारम्भं तु भवति एव यतोहि रामः आयाति इति गीतं तु देशे देशे प्रस्तुतः अस्मिन् प्रपञ्चे सर्वत्र इदानीं तस्य गानं इदानीं चलदस्ति अतः रामः निश्चयेन आयाति यदि रामस्य पुनरागमनं यदा अयोध्यायां भविष्यति तर्हि उत्तरायणपुण्यकालस्य तु सार्थकता भवत्येव अतः अहम् अद्य अस्य विषये किञ्चित् अहं बालकाण्डस्य विषये रामावतारस्य विषये राममन्दिरस्य अवतरणस्य विषये किञ्चित् तत्र विहङ्गवीक्षणं कर्तुमिच्छामि आदौ वयं पश्यामः वाल्मीकिरामायणं मूलग्रन्थं यद्वयं पठामः तद्वयं प्रामाणिकतया स्वीकुर्मः किमर्थम् इति चेत् बालकाण्डे द्वितीयसर्गे यदा वाल्मीकिः तत्र स्नानाय गच्छति तत्र सः क्रौञ्च पक्षीं सः पश्यति तत्र कश्चन व्याधः पक्षिणः हतं करोति तत्र वाल्मीकि नितरां खिन्नो भूत्वा तस्य मुखात् अनर्गळेन आयाति किं मा निषादप्रतिष्ठां त्वमगमः शाश्वती समाः यत्क्रौञ्च मिथुनादेकम् अवधि काममोहितम् तत्र मुनेः कारुण्यमागतः अतः कारुण्यात् सः झटिति किमपि उक्तवान् परं यत् महर्षेः शापवाक्यं यदासीत् तदपि छन्दोबद्धमासीत् अतः तत्र मुनेः विस्मयः अपि जातः
यदि मनसि दुःखमासीत् परं महर्षेः विस्मयः अपि जातः तत्र। कथम् एवम् अभवत् इति सः शिष्यानपि तद्विषये उक्त्वा सः मुहुर्मुहुः तस्य विषये एव सः चिन्तितवान् आसीत्। एवं सति तत्र महर्षेः आश्रमे चतुर्मुखब्रह्मणः आगमनम् अभवत्। ब्रह्मा आगत्य तत्र अर्घ्यपाद्यादिकं दत्त्वा तत्र आसने उपविष्टवान्। तत्र महर्षिः यद्यपि सः ब्रह्मणः पुरस्तात् आसीत्, महर्षेः मनसि तु स एव क्रौञ्चमिथुनादिकमेव सः तस्य श्लोकस्य एव पुनः पुनः महर्षेः मनसि तस्य एव पुनरावर्तनं जातमासीत्। अतः ब्रह्मा तस्य मनसि किं प्रचलति इति ज्ञात्वा ब्रह्मा वस्तुतः वदति, आमाम् अहं जानामि भवान् विस्मितः अस्ति कथं मया एवं विधं लिखितम् इति। अतः तद्विषये भवान् मा चिन्तयतु। वस्तुतः मत्छन्दात् नाम मम निर्देशात् सरस्वती भवतः वाण्याम् उपस्थिता अस्ति। अतः एव भवता तत् तादृशं श्लोकं तादृशस्य श्लोकस्य रचना अभवत् इति। पुनश्च ब्रह्मा आदिशति वाल्मीकिं। किम् आदिशति? धर्मात्मनो गुणवतो लोके रामस्य धीमतः वृत्तं कथय धीरस्य यथा ते नारदात् श्रुतम्। वयं तत्र पश्यामः नारदात् किं श्रुतम् इति। तत्र अहम् आगच्छामि निमेषान्तरे। पुनः चतुर्मुखब्रह्मा वदति, रहस्यञ्च प्रकाशञ्च यद्वृत्तं तस्य धीमतः रामस्य सह सौमित्रेः राक्षसानाञ्च सर्वशः। वैदेह्याश्चैव यद्वृत्तं प्रकाशं यदि वा रहः तच्चाप्यविदितं सर्वं विदितं ते भविष्यति इति उक्त्वा सः आश्वासनं ददाति। किं न ते वागनृता काव्ये काचिदत्र भविष्यति कुरु रामकथां पुण्यां श्लोकबद्धां मनोरमाम् इति। अत्र कस्यापि ग्रन्थस्य रचने आदौ प्रथमं विषयः अवगन्तव्यः, तत्र किं जातम् इति तु निश्चयेन अवगन्तव्यं भवति। तस्मात् अधिकं तस्य रचनाय वाग्बुद्धिः वाग्बलमपि अपेक्षितमस्ति, शब्दबलम् अपि अपेक्षितमस्ति। अतः शब्दबलं तु ब्रह्मणः छन्दात् सरस्वती महर्षेः वाण्याम् उपस्थिता आसीत्। इदानीं ब्रह्मा किं कथयति? भवान् तत्र उपविशतु, आचमनं कृत्वा तत्र उपविशतु। भवतः चक्षोः पुरतः सर्वं प्रचलति। तत्र रहस्यं वा यदि वा रहः, किं रहस्यं जातं तत्र, किं प्रकाशं जातं तत्र, तत्सर्वं भवान् ज्ञातुं शक्नोति। तत् ज्ञात्वा भवान् लिखतु इति। अतः ब्रह्म वदति, न ते वागनृता काव्ये, भवतः काव्ये एकमपि अनृतं न भवति, सत्यं किमपि न भवति। वाल्मीकिरामायणं परमं सत्यं परमं प्रामाणिकम् अस्माकं कृते, अतः इतिहासमिति कथ्यते। इदानीं तत्र तर्हि वाल्मीकिना प्रारब्धा रचना रामायणस्य। तत्र किम् अभवत्? वयं विशेषेण मूलरामायणस्य पठनं कुर्मः। यत्र 24,000 श्लोकानि सन्ति। तत्र किम् एकमेव रामायणमस्ति इत्युक्ते न। वाल्मीकिना बहूनि रामायणानि रचितानि। अन्यं रामायणमस्ति आनन्दरामायणम् इति, तस्यापि प्रामाणिकता अस्ति। तत्र किमित्युक्ते उदारवृत्तार्थपदैर्मनोरमैः तदास्य रामस्य चकार कीर्तिमान् समाक्षरैः श्लोकवरैः
यशस्विनो मुनिस्य काव्यं शतकोटिसम्मितम् इति अस्ति। अतः रामायणं शतकोटिसम्मितं। परम् अत्र तु वयं 24,000 श्लोकानि एव पश्यामः। अतः कथं शतकोटिप्रविस्तरम् इति चिन्तयामः। नाम आनन्दरामायणे किं भवति, पार्वती वस्तुतः परमेश्वरं पृच्छति, वस्तुतः रामेण दशवर्षसहस्राणि दशवर्षशतानि च इति अस्ति खलु रामायणे। 11,000 वर्षाणि रामः पृथिव्यां प्रशासनं कृतं। तर्हि अत्र मूलरामायणे तु न किमपि अस्ति। वस्तुतः तत्र रामस्य बाल्यमपि किञ्चिदेव अस्ति। अयोध्याकाण्डमस्ति, अरण्यकाण्डमस्ति, सुग्रीवेण सह मैत्री तत्र किष्किन्धाकाण्डे, पुनश्च सुन्दरकाण्डे सीता अन्वेषणं, पुनश्च युद्धकाण्डं। रामस्य पट्टाभिषेकसर्गे तत्र किञ्चिदेव दृश्यते। रामस्य प्रशासनं कथमासीत्, रामो रामो राम इति प्रजानाम् अभवन् कथाः, रामभूतं जगदभूत् रामे राज्यं प्रशासति इति ते अस्ति खलु। परं रामस्य प्रशासने अयोध्या कथमासीत्, पृथिवी कथमासीत्, राजवंशान् शतगुणान् स्थापयिष्यति राघवः इति अस्ति खलु। तत् सर्वं कथं कृतं रामेण इति पार्वती परमेश्वरं पृच्छति। परमेश्वरः अनुकम्पया सः साधुपृष्ठं महाभागे इत्युक्त्वा सः वदति, वाल्मीकिना कृतं देवी शतकोटिप्रविस्तरं रामायणं महाकाव्यं जगृहर्मुनयस्य ते। अस्य रामायणस्य शतकोटिप्रविस्तरस्य रामायणस्य तस्य पठनं वाल्मीकेः आश्रमे तत्र सञ्जातमासीत्। आश्रमे तत् पठन्ति स्म, कथयन्ति स्म ते मुदा तच्छ्रोतुम् अमराः सर्वे विमानैश्च दिवि स्थिताः। यदा रामायणस्य पठनं तत्र चलन् आसीत्, तत् श्रोतुं देवाः अपि विमानेषु आगत्य तत्र स्थित्वा ते सर्वे शृण्वन्ति स्म। श्रुत्वा सर्वं सविस्तारं वाल्मीकिं पुष्पवृष्टिभिः पवर्षुर् जयशब्दैस्ते मुनीश्वरम्। नाम ते सर्वे वाल्मीकेः जय जयकाराणि कृत्वा पुष्पवृष्टिमपि कृत्वा ते सर्वे मुदिताः अभवन्। तत्र ततो देवाः गन्धर्वा यक्षा नागा सकिन्नराः मुनीश्वरा गुह्यकाश्च पार्थिवा पद्मभूस्त्वहम् परस्परं ते कलहं काव्यार्थमादरात् ब्रह्माद्या निर्जरा सर्वे पन्नगादिति जान्नरान् इति। नाम इदानीं तैः श्रुतमस्ति रामायणं शतकोटिप्रविस्तरं रामायणं। ते सर्वे कलहं चक्रुः। किमर्थम्? इदं रामायणं वयं काव्यं विनेष्यामो इवं वाल्मीकिना कृतं दितिजा पन्नगा प्रोचुर्नेष्यामो रसातलम्। तत्र दितिजाः पन्नगाः ते किमुक्तवन्तः, वयं रसातलं नेष्यामः इदं काव्यम्। तत्र ऋषीश्वरा सभूपालाः प्रोचुकाव्यं हि भूतलात् इति। तत्र ये ऋषयः आसन्, ये भूपालाः आसन्, ते वयम् इदं काव्यं भूतलं नेष्यामः इति। नेतुं रसातलं स्वर्गं न दास्यामो वयं त्विदं काव्यार्थमिति ते चक्रुः कलहं रोमहर्षणम् इति। तत्र देवेषु, मनुष्येषु, गन्धर्वेषु सर्वेषु कलहं तत्र सञ्जातम्। तत्र इदानीं तु गन्तव्यम् आसीत् कुत्रापि कलहस्य निवारणाय। नाम कलहस्य तत्र नाम कथं कलहस्य निवारणं कर्तव्यमिति ते सर्वे शिवेन सह विष्णुं प्रति वैकुण्ठं गतवन्तः। तत्र वैकुण्ठं गत्वा कृतवान् गीतवाद्यादि तेन विष्णुरभ्यता अप्रथमान् तदा विष्णुः किमर्थं बोधितोऽस्म्यहम् इति। विष्णुः उक्तवान्, यः तु योगनिद्रायां भवति, अतः गीतवाद्येषु तस्य प्रबोधनं कृत्वा ते प्रार्थितवन्तः। किम् उक्तं सर्वं मया देवी कथितं तत् सविस्तरम् इति परमेश्वरः वदति। काव्यार्थं कलहं श्रुत्वा प्रहस्य जगदीश्वरः।
द्विधा विभज्य काव्यं तत् क्षणेन भक्तवत्सलः त्रयस्त्रिंशत्कोटिलक्षसहस्राणि पृथक् पृथक् शतानि स्त्रीणि श्लोकांश्च त्रयस्त्रिंशत् शुभावहान् दशाक्षरमितात्मन्त्रात् अभद्यत रमापतिः इति। तत्र विष्णुना त्रीणि भागानि कृत्वा त्रिषु लोकेषु रामायणस्य सङ्कलनं कृतवान् विष्णुः। तत्र अक्षरे याजमानाय परमेश्वरः वदति मह्यमपि किमपि ददातु, मह्यमपि अक्षरद्वयं ददातु रामायणादिति पृच्छति परमेश्वरः। तत्र द्वेक्षरे याचमानाय मह्यं शेषे ददौ हरिः उपदिशाम्यहं काश्याम् अत्यन्तकाले नृणां श्रुतौ इति। रामेति तारकं मन्त्रं तमेव विद्धि पार्वती इति परमेश्वरः वदति। अतः शतकोटिप्रविस्तरात् रामायणात् शिवेन राम इति अक्षरद्वयं प्राप्तं। तदक्षरद्वयं शिवः काश्यां मनुष्याणाम् अन्तकाले ये काश्यां भवन्ति ताम् उपदिशति। अतः तेषां मोक्षणं भवति। अतः रामशब्दस्य तावत् प्रसिद्धिः अस्ति। इदानीं वयम् अत्र आगच्छामः मूलरामायणे। आनन्दरामायणात् मया किमपि किञ्चित् स्वीकृतं, यतोहि शतकोटिप्रविस्तरम् इति कथयामः खलु। कथं शतकोटिप्रविस्तरम् इति वक्तुम् अहम् रामायणात् भागमिदं स्वीकृतं मया। इदानीं वाल्मीकेः मूलरामायणे वयं सर्वे जानीमः यत् आदौ नारदः तत्र आगच्छति। तपस्वाध्यायनिरतं तपस्वी वाग्विदाम्बरं नारदं परिपप्रच्छ वाल्मीकिर्मुनिपुङ्गवम्। तपस्वी वाल्मीकिः तपस्वाध्यायनिरतं वाग्विदाम्बरं मुनिपुङ्गवं नारदं परिपप्रच्छ। किं परिपप्रच्छ? कोऽन्वस्मिन् साम्प्रतं लोके गुणवान् कश्च वीर्यवान् धर्मज्ञश्च कृतज्ञश्च सत्यवाक्यो दृढव्रतः इति कृत्वा, नाम सः साक्षात् न कथयति यत् रामस्य कथाम् अहं श्रोतुमिच्छामि, भवान् जानाति वा इति। वाल्मीकेः कञ्चन कौतूहलम् आसीत् यत् साम्प्रतं नाम इदानीं मा वदतु पुरा कोऽपि आसीत्, कृतयुगे कोऽपि आसीत् इति मा वदतु। इदानीं कोऽपि अस्ति वा? कीदृशः नरः यः धर्मज्ञः, कृतज्ञः, सत्यवाक्यः, दृढव्रतः, चारित्रेण युक्तः, सर्वभूतेषु हितः, विद्वान्, समर्थः, प्रियदर्शनः, आत्मवान्, जितक्रोधः, युतिमान्, अनसूयकः। न तावत् तस्य बिभ्यति देवाश्च यदि तस्य क्रोधः भवति, देवाः अपि बिभ्यन्ति, ते अपि बिभ्यति। यदि जातरोषस्य संयुगे युद्धे देवाः अपि तेषामपि भीतिः रामात्। अतः एतादृशः नरः साम्प्रतं कः अस्ति इति वाल्मीकिना सश्रद्धं सविनयं नारदं मुनिपुङ्गवं परिपप्रच्छ। अतः अत्र अहं वक्तुमिच्छामि यत् अहं चिन्तयामि अत्र मूलरामायणे रामस्य बाल्यस्य विषये न तावत् प्रस्तावः। अतः यदि वयं भागवतं पठित्वा कृष्णस्य चरित्रं पठित्वा अत्र आगच्छामः, कृष्णः तु तस्य बाल्यलीला एव पुस्तकद्वयं भवति न्यूनातिन्यूनं। परं रामस्य बाल्यं तु मूलरामायणे न तावत् प्रसिद्धं। किञ्चिदेव महर्षिणा प्रायः 30 श्लोकानि उक्तानि, तावदेव, न तावत्, न तस्मात् अधिकम्।
नाम बाल्यलीलायाः बाल्यलीला लीला लीला बाल्यलीलानां विषये न तावत् उक्तम् अस्ति। बाल्यं नाम शिशुः, यदा रामः शिशुः आसीत् सः कीदृशः आसीत् तत्सर्वम् अत्र न प्रस्तुतं महर्षिणा। परम् अतः किमर्थम् इत्युक्ते अहं चिन्तयामि इदानीमेव वयं गुणानां विषये अस्माकं चर्चा जाता। अ, धर्मज्ञः, कृतज्ञः, सत्यवाक्यः, दृढव्रतः इत्यादि गुणाः। अहं चिन्तयामि वाल्मीकिरामायणमूलरामायणस्य ध्येयमस्ति रामस्य गुणानां कथनं। न तावत् रामस्य लीलानां विषये, परं रामस्य गुणानां कथनम्। अतः एव यदा ब्रह्मणा उक्तम् आसीत् पूर्वं न गुणान् कथय रामस्य इति तु आसीत् किल। अतः अत्र रामस्य गुणानां विषये एव अत्र प्रामुख्यता वर्तते इति अहं चिन्तयामि। अतः महर्षिः सः कथा तु वदति एव, परं सः झटिति झटिति अग्रे गच्छति कदाचित्। नाम यत्र सः कथायाः विषये, कथाप्रसङ्गस्य विषये तत्र महर्षेः न तावत् नाम तत्र न तावत् अवधानम् अस्ति इति भाति। यतोहि महर्षेः लक्ष्यमस्ति रामस्य गुणानां कथनम्। अत्र गुणानां कथने अहम् एकं वक्तुमिच्छामि। अहं तत् संस्कृते किं वदन्ति इति मम शब्दकोशस्य अभावात् अहम् एकम् अत्र आङ्ग्लपदं प्रयुज्यामि। इंटर्नल कंसिस्टेंसी इति। इंटर्नल कंसिस्टेंसी इत्युक्ते बालकाण्डे यो भावः स एव भावः अरण्यकाण्डे दृश्यते। अरण्यकाण्डे यो भावः स एव भावः युद्धकाण्डे दृश्यते। बालकाण्डे यः भावः स एव भावः युद्धकाण्डेपि दृश्यते। अहं कानिचन उदाहरणानि अहं प्रस्तौमि इदानीम् अग्रे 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 अहं प्रस्तौमि। अतः तत् अहं कथयामि इंटर्नल कंसिस्टेंसी इति। इंटर्नल कंसिस्टेंसी नाम तत्र भावस्य समन्वयमस्ति पूर्णतया। सहस्राणां श्लोकानाम् अनन्तरमपि भावस्य समन्वयः अस्ति। अतः केऽपि कथयन्ति केवलं वाल्मीकिना न रचितं, बहुभ्यः शिष्येभ्यः रचितम् अस्ति, तत्सर्वं सङ्कलितमस्ति, तत्सर्वं मिथ्या एव। अतः अहं चिन्तयामि मुहुर्मुहुः पठनेन निश्चयेन ज्ञायते। आमां यदा वयं कञ्चन श्लोकं वयं पश्यामः कस्मिन्नपि काण्डे, झटिति वयं तत् स्फुरति, आमाम् अयमेव भावः तत्र बालकाण्डे अपि आसीत्। तदहं चिन्तयामि वाल्मीकिरामायणस्य महान् विशिष्टता अस्ति। अत्र वाल्मीकिना कथं रचितमासीत् नाम वाल्मीकेः प्रस्तुतिः रामायणस्य यद्वयं नाम तत्र आदौ सः एतेषु दिनेषु यदा वयं विज्ञाने तत्र पेपर्स् इति कथयामः खलु, वयं अस्माकं परिशोधनासु यद्वयं प्राप्नुवामः तत्सर्वं तत्र लिखित्वा वयं प्रेषयामः। तत्र आदौ एब्स्ट्राक्ट् इति भवति। नाम तत्र मूलकथनं भवति, समग्रेण किम् अभवत्, अस्मिन् कार्ये किम् अभवत् इति समग्रेण वयं कथयामः। ततः अहं चिन्तयामि संक्षिप्तरामायणं तथैव प्रथमः सर्गः समग्ररामायणं। तत्र क्लुप्ततया उक्तं किम् अभवत् इति। अस्य ग्रन्थस्य अयं विषयः इति तत्र प्रतिपादितमस्ति। पुनश्च द्वितीयसर्गे तु कथं ग्रन्थस्य रचना अभवत् इति तद्विषये चर्चा जाता एव।
ब्रह्मणा वरं प्राप्तं महर्षिः, अतः तत्र ग्रन्थस्य विषयस्य अवलोकनम् अपि तस्य शब्दकोशस्य पूरणमपि अभवत्। अतः ग्रन्थरचनाय यानि उपकरणानि आवश्यकानि तदपि महर्षिणा प्राप्तम्। तृतीयसर्गे यद्वयम् अनुक्रमणिका इति वदामः खलु, तदनुक्रमणिका वयं तृतीयसर्गे वयं तत्र द्रष्टुं शक्नुमः। नाम यथा अभिरामस्य रामस्य तत्सर्वं कर्तुमुद्यतः, कामार्थगुणसंयुक्तं धर्मार्थगुणविस्तरं। नाम तत्र तु पुरुषार्थानां विषये अस्ति, परम् अत्र तथाभिषेकं रामस्य कैकेय्या दुष्टभावतां विघातं चाभिषेकस्य रामस्य च विवासनं। नाम अत्र महर्षिः अभिषेकं रामस्य इति अनुक्रमणिकायाम् एकः विषयः। कैकेय्या दुष्टभावताम् इति, विघातम् अभिषेकस्य विघातम् इति, रामस्य विवासनम् इति महर्षिणा अनुक्रमणिका कृता अत्र तृतीयसर्गे। चतुर्थे सर्गे अस्य ग्रन्थस्य कथं प्रसारं जातं लोके इति लवकुशाभ्यां सह दर्शयति। अतः अहं चिन्तयामि, महर्षेः अत्र अत्र रचनाकौशलं यदस्ति तत्तु निश्चयेन अनुसरणीयमस्ति इति अहं चिन्तयामि। वस्तुतः एषु दिनेषु तत्र बहुत्र वाल्मीकिप्रशस्तिः इति अस्ति, कर्णाटके अपि अस्ति। परम् अहं चिन्तयामि, साहित्ये विशेषतः देशीयस्तरे वाल्मीकिपुरस्कारः, वाल्मीकिप्रशस्तिः इति निश्चयेन ग्रन्थरचनायां तत्र भवेदिति अहं विश्वसिमि। अस्तु, तर्हि अग्रे गत्वा यथा मया उक्तं, समग्रं वाल्मीकिरामायणं रामस्य गुणानां कथनमेव इति उक्तमेव खलु। तत्र यदि वयं चिन्तयामः, धर्मज्ञः नाम यः धर्मं जानाति, रामः धर्मं निश्चयेन जानाति। अतः कथमासीत् रामस्य, सः पितुः समीपे गच्छति, स्वनामं कथयित्वा सः नमस्कारं करोति, पितरं। तथैव सः यदा तस्य गुहस्य समीपे गच्छति, कथं सः धर्मं जानाति। तत्र वस्तुतः गुहः सर्वम् आनयति, फलानि सर्वाणि आनयति, रामः किमपि न स्वीकरोति, केवलं जलं पीत्वा तद्रात्रं सः विश्रमति खलु। अतः सः धर्मज्ञः। किं धर्मः, तस्य कः धर्मः इति निश्चयेन जानाति। निश्चयेन वयं मुहुर्मुहुः द्रष्टुं शक्नुमः रामायणे। यदपि वयं पठामः, तत् पठनसमये आमां इदं धर्मज्ञस्य उदाहरणम् इति वयं ज्ञातुं शक्नुमः। तथैव कृतज्ञः तु निश्चयेन वयं जानीमः, सः हनुमदालिङ्गनं कृतज्ञतायाः उत्तमम् उदाहरणमस्ति। तत्र बहुत्र वस्तुतः उदाहरणानि सन्त्येव रामस्य कृतज्ञतायाः। वस्तुतः अयोध्याकाण्डे कथयन्ति, सः एकमपि उपकारं यदि कोऽपि करोति, सः निश्चयेन स्मरति। शतमपि अपकाराः ये कुर्वन्ति तत् तन्न स्मरति इति तत्र तु कथयन्ति एव। अतः सः कृतज्ञः, सत्यवाक्यः। आम्, तत्तु सत्यपराक्रमः इति मुहुर्मुहुः आयाति। रामस्य सत्यवाक्यस्य विषये तत्र उदाहरणस्य आवश्यकता एव नास्ति इति मे मतिः। दृढव्रतः वस्तुतः तस्य व्रतः आसीत्, कथं पितृवाक्यपरिपालनं तत् व्रतमासीत् खलु। अतः यद्यपि अयोध्याकाण्डे यः कोऽपि वदति आगच्छतु, पुनरागच्छतु, अयोध्याः पालनं करोतु इति, सः न स्वीकरोति। दृढव्रतः, चारित्रेण युक्तः। रामस्य चरित्रं वयं तु जानीमः, सः युक्तचरित्रः। अतः प्रजानाम् आदरणस्य पात्रम् अपि आसीत्। सर्वभूतेषु हितः नाम, तत्र अरण्यकाण्डे यदि वयं पश्यामः, सः
जाधस्यापि अन्तिमसंस्कारं करोति, कबन्धस्यापि करोति। यद्यपि स न जानाति कबन्धेन तस्य उपकारं भवति इत्यपि आदौ न जानाति, तथापि तस्यापि सः अन्तिमसंस्कारं करोति। जटायुषः अपि करोति। अतः तत्र सः सर्वभूतेषु हितः। विद्वान् रामस्य यदि वयं अयोध्याकाण्डस्य प्रथमसर्गस्य पठनं कुर्मः, तत्र रामः सर्वेषां विषये रामस्य तत्र तस्य सर्वेषु विषयेषु तस्य प्रवेशः आसीत् इति वयं निश्चयेन जानीमः। न केवलं प्रवेशः आसीत्, परं सः अभिज्ञः आसीत् सर्वेषु विषयेषु। सः समर्थः, प्रियदर्शनः। पुनश्च अयोध्याकाण्डं यदि वयं पठामः, 16 सर्गे 17 सर्गे 16 सर्गे यञ्च रामो न पश्यति यश्च रामो न पश्येत् इति श्लोकेन वयं ज्ञातुं शक्नुमः। सः प्रियदर्शनः। कोऽपि यदि रामं द्रष्टुम् अशक्तः आसम्, यदि रामः तन् न दृष्टवान्, तदा ते तु आत्मानमेव निन्दन्ति। अद्य मम दिनं सुदिनं नास्ति, मम जीवनं व्यर्थम् इति ते आत्मानं निन्दयन्ति, लोकमपि विगर्हयति। इदानीं चिन्तयतु, ये केऽपि अयोध्यां न गच्छन्ति, तेषां किं भविष्यति इति वयं ज्ञातुं शक्नुमः। आत्मवान् नाम यः महता यः तस्य सामर्थ्यं किम् इति सः स्वयं जानाति। सः कदापि विस्मितः न भवति तस्य सामर्थ्यस्य विषये। यद्यपि सः दुन्दुभेः कायं नाम शतयोजनानि सः क्षिपति, तदापि तस्य विस्मयः न भवति। यद्यपि 7 ताळानां एकैव शरे सः छेदनं करोति, तथापि तस्य विस्मयः न भवति तस्मिन् विषये। क्रोधः। आम्, अरण्यकाण्डे तु सः भृशं क्रोधितम् अभवत्। अहं सृष्टेः एव विनाशं करोमि इति गतवान्। परं यथा लक्ष्मणेन उक्तं, न तथा मास्तु, भवान् तु आदौ स्वप्रयत्नं करोतु इति। सः क्रोधस्य उपरि तस्य नियन्त्रणमासीत्। अतः सः झटिति आम्, तत् क्रोधं त्यक्त्वा सः लक्ष्मणस्य वाक्यं श्रुत्वा अग्रे गतवान्। द्युतिमान्, को अनसूयकः। रामस्य द्युतेः विषये तु अत्र अहं न वक्तुमिच्छामि, तत्तु सर्वे जानन्ति एव। अनसूयकः नाम तत्र तस्मिन् तु असूया इति नास्ति एव। सः अनसूयकः इति नाम तद् वयं ज्ञातुं शक्नुमः। युद्धकाण्डे अन्ते यदा सः हनुमन्तं प्रेषयति भरतं प्रति, तत्र गत्वा पश्यतु तस्य इङ्गितं कीदृशम् अस्ति इति। यतोहि यद्यपि सः चित्रकूटम् आगतवान् मां ततः नेतुं, तथापि सः पितृपैतामहं राज्यं सः तस्य अनुभवं करोति। अतः न जाने यदि तस्य मनः परिवर्तनम् अभवत्। अतः चिन्तयतु एकवारम् इति। सः अनसूयकः एव। बिभ्यति देवाश्च जातरोषस्य संयुगे। अत्रापि वयं युद्धकाण्डे द्रष्टुं शक्नुमः। समुद्रः यदा आसीत्, रामः दिनत्रयं तत्र समुद्रस्य पुरतः स्थित्वा ध्यानं कृतवान्। कृपया किमपि सूचयतु कथं समुद्रस्य तरणं करणीयम् इति। परं समुद्रेण किमपि नोक्तं। तदा यदा रामः रोषं प्राप्तवान्, समुद्रः झटिति आगत्य क्षमां याचति। अतः ईदृश मुहुर्मुहुः आयाति। कस्य बिभ्यति देवाश्च जातरोषस्य संयुगे इति। अतः अहं चिन्तयामि, मुहुर्मुहुः अत्र सम्पूर्णं रामायणं रामस्य गुणानां, मूलरामायणं रामस्य गुणानां कथनमेव। अतः किम् अभवत्, रामस्य
रामजननस्य विषये तत्र किञ्चित् लघुत्वमेव लघुत्वमेव सञ्जातं तत्र। वयं आम्, अन्यं विषयम् अस्ति तत्र, अन्यः विषयः साम्प्रतत्वस्य विषये। यतोहि द्वितीयश्लोके एव महर्षिणा पृष्टमासीत् कोऽन्वस्मिन् साम्प्रतं लोके इति। इदानीं तत्र 90तमे श्लोके प्रहृष्टमुदितो लोकस्तुष्टः सुधार्मिकः निरामयो ह्यरोगश्च दुर्भिक्षभयवर्जितः तथा आसीत् रामस्य राज्यम्। न पुत्रमरणं किञ्चित् द्रक्ष्यन्ति पुरुषा क्वचित् नार्यश्चा विधवा नित्यं भविष्यन्ति पतिव्रतः इति तत्र तावत्पर्यन्तं भूतकाले आसीत्, इदानीं तु भविष्यवाणी अस्ति ततः। अतः यदि एकस्मिन् समये वयं भूतकालस्य विषये वदामः, पुनश्च भविष्यत् कथं भवति इति वदामः, तर्हि वयं तु वर्तमानकाले एव इदानीम् आसम् इति निश्चयेन ज्ञायते तत्र। अतः ग्रन्थस्य साम्प्रतत्वस्य विषये तत्र नितरां प्रामाणिकम् इति अहं चिन्तयामि। पुनश्च यद्यपि यस्यैकश्लोकपठने फलं सर्वफलाधिकम् इत्यादिकम् अस्ति, रामायणे न तावत् फलश्रुतिः दृश्यते। कुत्रापि एव कुत्र एव दृश्यन्ते फलश्रुतयः। परं प्रथमे सर्गे संक्षिप्तरामायणे फलश्रुतिः अस्ति। पठन् द्विजो वाग्वृषभत्वमीयात्। द्विजः यदि पठति तस्य भाषायाः वृषभत्वं भवति तत्र इति। स्यात् क्षत्रियो भूमिपतित्वमीयात्। क्षत्रियः यदि पठति तस्य भूमिपतित्वं सिद्ध्यति, नाम सः राजा भवति इति। वणिक्जनः पण्यफलत्वमीयात्। वणिक्जनाः ये सन्ति तेषां पण्यफलं भवति, नाम तेषां धनसमृद्धिः भवति। जनस्य शूद्रोऽपि महत्त्वमीयात्। शूद्राः अपि महत्त्वं प्राप्तुं शक्नुवन्ति रामायणस्य पारायणे इति। यदा आदौ रामायणस्य प्रार्थनायां मया उक्तं वेदवेद्ये परे पुंसि जाते दशरथात्मजे वेदः प्राचेतसादासीत् साक्षात् रामायणात्मना। नाम वेदः एव साक्षात् रामायणरूपेण अत्र अवतीर्णमस्ति। अतः रामायणस्य पठने सर्वेषां निश्चयेन सर्वेषां तत्र अधिकारो वर्तते, सर्वेषां सुखमपि भवति इति अत्र प्रथमे सर्गे फलश्रुतिः वर्तते। तृतीयसर्गः तु अनुक्रमणिका अस्ति, यदा पूर्वमेव मया उक्तम्। उदाहरणः जन्मरामस्य सुमहद् वीर्यं सर्वानुकूलतां लोकस्य प्रियतां क्षान्तिं सौम्यतां सत्यशीलताम् इति। पुनश्च नानाचित्रकथाश्चान्या विश्वामित्रसमागमे। नाम तत्र सः केवलं प्रायः सर्गाणामपि विषयाणाम् उल्लेखः एव करोति तत्र इति। जानक्याश्च विवाहं च धनुषस्य विभेदनं रामविवादं च गुणान् दशरथेस्तथा इति तत्सर्वम् अनुक्रमणिका। एतेषु दिनेषु वयं ग्रन्थेषु तत्र बिन्दुरूपेण वयं तत्र स्थापयामः। परं पश्यतु अनुष्टुभिः कियत् सुन्दररूपेण अत्र महर्षिणा दत्तं, तत् मह्यं बहु रोचते। तत्र चतुर्थे सर्गे ततु मेधाविनौ दृष्ट्वा वेदेषु परिनिष्ठितौ वेदोपबृंहणार्थाय तावग्राहयत प्रभुः। काव्यं रामायणं कृत्स्नं सीतायाश्चरितं महत् पौलश्च वधमित्येव चकार चरितं व्रतः इति। नाम तत्र सीतायाश्चरितं महत् रामायणं नाम किं, सीतायाश्चरितं महत्। रामस्य अयनम् अस्ति एव तत्र नाम्नि, परं सीतायाश्चरितं महत् पौलस्य वधम् इति महर्षिणा नामकरणं कृतं तत्र। प्रशस्यमानौ सर्वत्र कदाचित् तत्र गायकौ। अतः किमर्थम् एतस्य प्रसारणं भवतु इति महर्षिणा चिन्तितं। वेदोपबृंहणार्थाय तावग्राहयत प्रभुः। काव्यं रामायणं कृत्स्नं सीतायाश्चरितं महत्। वेदोपबृंहणार्थाय, वेदस्य प्रसारणाय। यतोहि लवकुशौ अपि वेदविदौ
तावपि तत्र महर्षेः आश्रमे स्थित्वा वेदान् अधीतवन्तौ। अतः लवकुशौ एव आदौ अस्य रामायणस्य ताभ्यामेव गानम् अभवत्। कुत्र अभवत्? अयोध्यायां राजवीथिषु रामायणस्य गानम् अभवत्। इदानीमपि तत् भवितव्यमस्ति। अयोध्यायां कुत्रापि तत्र राजमार्गेषु वयं तत्र रामायणस्य पारायणं कुर्मः इति अहं चिन्तयामि। यद्यपि इदानीं त्रेतायुगं नास्ति, परं तथापि तत्र तथा कर्तुं शक्नुमः इति अहं चिन्तयामि। तत्र यदा लवकुशौ तत्र प्रायतः स्मः तत्र अयोध्यायां राजवीथिषु रथ्यासु राजमार्गेषु ददर्श भरताग्रजः। ततस्तुतौ रामवचः प्रचोदितौ अगायतां मार्गविधानसम्पदा सचापि रामः परिषद्गतः शनैः बुभूषया सक्तमना बभूव। अतः यदा ते तत्र गीतवन्तौ अयोध्यायां राजवीथिषु, कदाचित् रामः राजमार्गे अटति स्म। तेनापि श्रुतम्, अहं किमिदं बहु सुन्दरं वर्तते, अक्षरबद्धमस्ति, छन्दोबद्धमस्ति, तत्र तेपि तत्र किं तन्त्रीलयसमन्वितमस्ति, अहमपि श्रोतुमिच्छामि इत्युक्त्वा, सः तु राजा आसीत्, अतः कुशीलवौ नीत्वा सः स्वप्रासादं गतवान्। तत्र प्रासादे सर्वान् तत्र आमन्त्र्य, भरतलक्ष्मण शत्रुघ्नाः तत्र शत्रुघ्नान् तत्र आमन्त्र्य, आं शृणोतु, उपविशतु, शृणोतु, कियत् सुन्दरम् अस्ति गानमिति सोऽपि मनःशान्त्यर्थं रामायणस्य श्रवणं कृतं रामेण। तत्र ते किं वदन्ति, तौ किं वदतः लवकुशौ, इक्ष्वाकूणामिदं तेषां राज्ञां वंशे महात्मनां महदुत्पन्नमाख्यानं रामायणमिति श्रुतम् इति ते कथयन्ति। तदिदं वर्तयिष्यावः सर्वं निखिलमादितः धर्मकामार्थसहितं श्रोतव्यमनसूयया। नाम तत्र पञ्चमे सर्गे तद् इदं वर्तयिष्यावः इति द्विवचनस्य प्रयोगम् अस्ति तत्र। नाम किं तत्र लवकुशौ कथयन्तौ रामायणस्य कथा, तदा रामः श्रुतवान्। अतः सम्पूर्णं वाल्मीकिरामायणं मूलरामायणं नेपथ्ये एव अस्ति, बैकग्राउंड फ्लैश बैक इति। अतः यदा वयं पारायणं कुर्मः रामस्य पुरतः, वयमपि लवकुशाः एव। अतः तथा वयं चिन्तयित्वा समग्रं रामायणं रामेण एव श्रुतं, रामेण तस्य आमोदमुद्रा अपि तत्र स्थापिता, अतः रामायणस्य प्रामाणिकता। अत्र इदानीं किञ्चित् अग्रे गच्छामः। आदौ अयोध्यायाः तत्र वर्णनं भवति, पुनश्च तत्र अमात्याः कीदृशाः, अर्षयः कीदृशाः, वसिष्ठादि अर्षयः, पुनश्च अयोध्यायां कीदृशाः जनाः। तत्र मह्यं वृक्षं रोचते, नाकुण्डली नामुकुटी नास्रग्वी नाल्पभोगवान् नामृष्टो न नलिप्ताङ्गो न सुगन्धस्य विद्यते। नाम न अकुण्डली न अमुकटी न न अस्रग्वी न अल्पभोगवान् न अमृष्टो इति तत्र नाम तत्र विलोमद्वयं वर्तते। अतः तत्र सर्वे कुण्डलिनः, तत्र सर्वे मुकुटिनः, तत्र सर्वे स्रग्विनः इति वयं तत्र भृशं तत्र उन्नतः प्रयोगः तत्र नाम तत्र भाषाज्ञानाय महते लाभाय निश्चयेन। तत्र पुनः अग्रे गच्छति, दशरथः चिन्तयति, किमर्थं सुतार्थं तप्यमानस्य नासीद् वंशकरः सुतः। दशरथः प्रायः 60 वर्षसहस्राणि जीवनम् अभवत् तस्य। तावत्पर्यन्तं सः राजशासने भृशं मग्नः आसीत्। वंशकरः सुतः अपि नासीत् इति अपि न बुद्धवान् इति भाति। अतः
सः सुतार्थं वाजिमेधेन किमर्थं न यजाम्यहम् इति चिन्तयति। अहं किमर्थम् अश्वमेधयज्ञं न करोमि सुतार्थम् इति सः चिन्तयित्वा सः प्रतिपादयति। सुमन्त्रः इति तस्य कश्चन मन्त्रिः मन्त्री सः सुमर्थं सः सूचयति, प्रतिपादयति। सः राजसभां आमन्त्र्य तत्र प्रतिपादयति, अहं वाजिमेधं नाम अश्वमेधयज्ञम् अहं कर्तुमिच्छामि इति। तत्र सर्वे ओम् इति वदन्ति। तत्र सुमन्त्रः यदि भवन्तः तत्र अयोध्याकाण्डं स्मरन्ति, सुमन्त्रस्य एकः विशेषणमस्ति पुराणवित्। नाम सः पुराणं जानाति, सः समग्रं पुराणं जानाति, कस्य किं भवति इति। अतः पुराणे या कथा अस्ति, सनत्कुमारकथितं कथा अस्ति, यत्र दशरथस्य कथं वाजिमेधेन तत्र तत्र तस्य पुत्रचतुष्टयं भवति इत्यपि पुराणे अस्ति सनत्कुमारकथा। तदपि सुमन्त्रः जानाति। अतः सः झटिति आमां मया पठिता सा कथा। अतः तत्र उल्लिखितमस्ति, भवान् शृङ्गगिरिं गच्छतु। नाम तत्र अर्षशृङ्गः ऋषिः अस्ति। आम्, वस्तुतः सः इदानीं तु जामाता अस्ति, अङ्गदेशस्य राज्ञः जामाता अस्ति। अर्षशृङ्गः भार्या शान्ता अस्ति। भवान् तत्र गत्वा निमन्त्रयतु अर्षशृङ्गम् इति सुमन्त्रः कथयति। अतः राजा तत्र गच्छति, अर्षशृङ्गम् आनयति सभार्यम् आनयित्वा तत्र अयोध्यायां तान् स्थापयित्वा तत्र एकवर्षात्मकं वाजिमेधं सः आचरति। अश्वमेधाचरणेन तत्र तत्र अश्वमेधप्रकरणे तत्र किञ्चित् यद्वयं वेदोपबृंहणार्थम् इत्युक्ते वेदवेद्ये परे पुंसि, नाम रामायणं तु साक्षात् वेदस्य एव अवतरणम् इति वक्तुं तत्र यज्ञस्य अनन्तरं दशरथः दानं करोति, भूमेः दानं करोति। तत्र प्राचीं होत्रे ददौ राजा स्वकुलवर्धनः, नाम होत्रेभ्यः सः प्राचीं दिशिं तां भूमिं ददाति। अध्वर्यवे प्रतीचीं तु ब्रह्मणे दक्षिणांशं अध्वर्येभ्यः प्रतीचीं दिशि, ब्राह्मणेभ्यः दक्षिणां दिशि, उद्गात्रे उदीचीं दिशि। यतत्र प्रतिपादितमस्ति रामायणे अश्वमेधप्रकरणे, कृष्णयजुर्शाखे अश्वमेधप्रकरणे तत् प्रतिपादनमपि तथैव अस्ति। अतः वेदे यदस्ति रामायणे अपि तदेव स एव रीत्या अत्रापि वर्णितमस्ति। अतः वेदस्य पुनर्कथनमेव, काव्यरूपेण कथनमेव रामायणम् इति वयं तत्र ज्ञातुं शक्नुमः। तद् एकमेव उदाहरणं नास्ति, अनेकानि उदाहरणानि सन्ति। वस्तुतः यदि वयं वेदमपि पठामः, रामायणमपि पठामः, तत्र निश्चयेन अन्वयः तु बहुत्र निश्चयेन भविष्यति इति अहं चिन्तयामि। पुनश्च तत्र अश्वमेध यज्ञं सम्यक् जातं, तस्य अनन्तरं पुत्रकामेष्टियज्ञमपि सम्यक् अभवत्। इष्टिः तत्र इष्टेः अनन्तरं सः स राजा तत्र पायसं प्राप्नोति। पायसं तस्य भागानि कृत्वा सः कौसल्यां, सुमित्रां, कैकेयीं सः दास्यति इति तु प्रायः सर्वे जानन्ति एव। तत्र महर्षिः किञ्चित् अन्यत्र गच्छति। यतोहि रामायणं तु न केवलं रामस्य अयनं वानराणाम् अवतरणेन विना तत्तु असम्पूर्णमेव। अतः तत्र 17 सर्गे महर्षिः वानराणाम् उत्पत्तिः कथमभवत् तस्य विषये अपि सः वदति। यदा आदौ ब्रह्मा तत्र विष्णोः समीपे गत्वा सः प्रार्थयति, अत्र पृथिव्यां
तु रावणो नाम कश्चन राक्षसः सः वृषम् अराचकं करोति, अतः तस्य निधनस्य कोऽपि उपायं सूचयतु इति सः ब्रह्मा देवेभ्यः सह तत्र गत्वा विष्णुं प्रार्थयति खलु। तत्र विष्णुः वदति, आं निश्चयेन अहमेव आगच्छामि, मनुष्यरूपेण आगच्छामि, दशरथस्य पुत्ररूपेण आगच्छामि, आगत्य न केवलं रावणस्य वधं करोमि, अपि तु दशवर्षसहस्राणि दशवर्षशतानि अहं पृथिव्याम् अहं राज्यं करोमि। राज्यं कृत्वा राजा कथं भवेत् इति अहं दर्शयामि। अतः एव इदानीमपि बहूनि नाम तत्र सहस्राणि वर्षाणि अतीतानि, परम् इदानीमपि वयं रामराज्यम् इति वयं वदामः। रामराज्यमेव प्रायः तत्र शासनस्य चरमोत्कर्ष स्थितिः इति वयं निश्चयेन वक्तुं शक्नुमः। अतः तत्र तदनन्तरं किं भवति, तत्र ब्रह्मा भवति, आम्, यदि विष्णुः गच्छति, स एक एव गच्छति चेत् तत्र अलं न भवति। अतः सः किं वदति, तत्र सप्तदशे सर्गे सः वदति, सत्यसन्धस्य वीरस्य सर्वेषान्नो हितैषिणः विष्णो सहायान् बलिनः सृजध्वं कामरूपिणः मायाविदश्च शूरांश्च वायुवेग समाञ्जवे नयज्ञान् बुद्धिसम्पन्नान् विष्णुतुल्यपराक्रमान्। अतः तत्र ते सर्वे देवाः, सः सर्वान् देवान् सूचयति, भवान् तत्र गच्छतु, वानरीषु भवान् पुत्रान् जनयतु इति इत्युक्त्वा सः वदति, पूर्वमेव मया सृष्टो जाम्बवान् वृक्षपुङ्गवः इति। वृक्षपुङ्गवः पुनरेव, जाम्बवान् तु ब्रह्मणः पुत्रः एव सः, अतः पूर्वमेव मया सृष्टः, सोऽपि तत्र भवति, अतः चिन्ता नास्ति, सः निश्चयेन तस्य पात्रस्य पोषणं सः करोति, भवन्तः अपि सर्वे तत्र गत्वा पुत्रान् जनयन्तु इति सः सर्वान् निर्देशयति। तत्र तस्य विषये न तावत् किमर्थं देवानां तत्र पुत्राः, तेषां का विशिष्टता इत्युक्ते, अत्र ते सृष्टा बहुसाहस्रा दशग्रीववधोद्यताः अप्रमेय बलावीरा विक्रान्ता कामरूपिणः ते गजाचलसङ्काशा वपुष्मन्तो महाबलाः गोपुच्छाः क्षिप्रमेवाभिजज्ञिरे इत्युक्त्वा, यस्य देवस्य यद्रूपं वेषो यश्च पराक्रमः अजायत सबन्तेन तस्य तस्य पृथक् पृथक्, नाम यस्य देवस्य यद्रूपम् अस्ति, तस्य या विशेषता अस्ति, सा एव विशेषता, तदेव रूपं तस्य पुत्रस्य अपि भवतु इति। नाम अहम् अत्र सूचयामि कथं तस्य अपि अन्वयः अस्ति अन्यत्र इति, यद्मया उक्तम् इंटर्नल कंसिस्टेंसी इति। अत्र एकम् उदाहरणं स्वीकुर्मश्चेत्, विश्वकर्मात् अजनयन् नलं नाम महाहरिं पावकस्य सुतः श्रीमान् नीलोऽग्निसदृशप्रभः इति। विश्वकर्मणः पुत्रः नलः, वयं जानीमः नलसेतु इति। तेन एव नलसेतु निर्मितमस्ति। युद्धकाण्डे यदि वयं पश्यामः, वस्तुतः रामः अपि कथयति युद्धकाण्डे, तत्र नलसेतु निर्मितं वर्तते। यद्यपि वयं रामसेतुः इति वदामः, तत् नलसेतु नाम्ना कथयति रामः। तथैव पावकस्य सुतः श्रीमान् नीलोऽग्नि सदृशप्रभा, नाम यादृशः विश्वकर्मा सः प्रसिद्धः निर्माणाय, तादृशः एव प्रसिद्धः नलोऽपि। तथैव तत्र पावकस्य सुतः श्रीमान् नीलोऽग्निसदृशप्रभः, अस्मिन् विषये तत्र रावणकिरीटभङ्गे नीलः गच्छति रावणेन सह युद्धं कर्तुं।
तत्र किं भवति, सः नीलः तत् रावणं क्षं सः नाम ताडयति, पुनः तस्य अ, अ, तेन सह सम्यक् युद्धं करोति। अन्ते सः रावणः, सः वृक्षं खिन्नः भवति। सः खिन्नो भूत्वा सः सः किं करोति, आग्नेयास्त्रस्य पावकास्त्रस्य प्रयोगं करोति नीलं प्रति। परं तत्र महर्षिः किं वदति, पितृमाहात्म्य संयोगात् आत्मनश्चापि तेजसा जानुभ्याम् अपतद्भूमौ न तु प्राणैर्व्ययुज्यत इति वदति। नाम यद्यपि पावकास्त्रः तस्य प्रति प्रयोगं कृतं रावणेन, यतोहि सः पितुर्माहात्म्यात्, सः अग्नेः पुत्रः, सः पावकस्य पुत्रः, अतः पावकास्त्रं तस्य किमपि न कर्तुं, पावकास्त्रं पावकं किं करोति तथैव पावकास्त्रं नीलमपि किमपि कर्तुम् अशक्तः आसीत् इति। तस्यापि स्वतेजसा अपि अस्ति, निश्चयेन नीलस्य स्वतेजसा अपि अस्ति। सतेजः अग्नेः पुत्रत्वेन एव प्राप्यते इति तत्र महर्षेः तत्र अहं पुनश्च तु वयं बहुत्र पश्यामः, हनुमतः विषये आयुवेगसमोजवे इति बहुत्र निश्चयेन अस्ति एव। अतः तत्र अहं चिन्तयामि, बालकाण्डे यो भावः, बालकाण्डे 17 सर्गे यो भावः, युद्धकाण्डे 59तमे सर्गे स एव भावः तत्रापि प्रस्फुटितं भवति इति अहं मुहुर्मुहुः वदामि। इदानीं वानराणां जननम् अभवत्, अतः इदानीं रामस्य जननं, रामस्य जननं क्लुप्ततया वयं निश्चयेन अत्र पश्यामः। पायसस्य स्वीकरणानन्तरं कौसल्या, सुमित्रा, कैकेयी, ते सर्वे, ताः सर्वाः पायसस्य अशनं कृतं। तदनन्तरं 12 मासे तेषां पुत्रजननम् अभवत्। तत्र तश्च 12 मासे चैत्रे नवमिके तिथौ नक्षत्रे दितिदैवत्ये स्वोच्च संस्थेषु पञ्चसु ग्रहेषु कर्कटे लग्ने वाक्ता विन्दुना सह प्रोद्यमाने जगन्नाथं सर्वलोक नमस्कृतं कौसल्या जनयद्रामं सर्वलक्षण संयुतम् इति। नक्षत्रे दितिदैवत्ये नाम पुनर्वसु नक्षत्रं, रामस्य पुनर्वसु नक्षत्रं, पुनर्वसु नक्षत्रे रामस्य जननम् अभवत् तत्र। यतोहि कौसल्यायै पायसस्य अर्धभागं दत्तमासीत्, अतः विष्णोरर्धं महाभागं मैक्ष्वाकुवर्धनं कौसल्या सुषुभे तेन प्रेणामित तेजसा यथा वरेण देवानाम् अदितिर्वज्रपाणिना इति। तत्र तस्य तुलना इन्द्रेण सह अस्ति। रामस्य कौसल्या कथं शुशुभे रामजननेन, नाम यथा अदितिः इन्द्रजननेन शुशुभे, तथैव कौसल्या अपि रामस्य जनने शुशुभे इति महर्षिः तत्र तुलनां करोति। इदानीं यदि येषु दिनेषु यद्वयं पश्यामः, इन्द्रः इति वदामश्चेत् बहवः चिन्तयन्ति सः स्त्रीलोलः, सः सुखेषु रक्तः इति। परं तथा न। इन्द्रः महान् बलवान्। अतः इन्द्रस्य, सः राजा, वस्तुतः कथयन्ति सः स्वर्गलोकस्य पालनं करोति। वस्तुतः कथयन्ति पृथिव्यां सर्वे राजानः भवितुं न प्रभवन्ति। अतः ये ये राजानः भवितुं प्रभवन्ति, तेषु इन्द्रस्य अंशः विद्यते इत्येव कथयन्ति। अतः येषु इन्द्रस्य अंशः नास्ति, सः राजा भवितुं नार्हति इत्येव कथयन्ति। अतः इन्द्रः अस्ति राजा। अस्माकं दुर्भाग्यमेव यद्वयं शास्त्रात् दूरं गतवन्तः, इन्द्रस्य विषये बहवः अनभिज्ञः इति अहं चिन्तयामि। परं रामायणे यदि वयं पश्यामः, मुहुर्मुहुः इन्द्रस्य तत्र निश्चयेन इन्द्रस्य विषये प्रस्तावनं वर्तते बहुधा। तथैव
लक्ष्मणस्य जननम् अभवत्, भरतस्य, शत्रुघ्नस्य तेषां जननमपि अभवत्। ते कथम् आसन् ते सर्वे नाम बाल्यात् प्रभृति सुस्निग्धौ लक्ष्मणो लक्ष्मीवर्धनः रामस्य लोकरामस्य भ्रातुर्ज्येष्ठस्य नित्यशः। लक्ष्मणः सुस्निग्धः लक्ष्मीवर्धनः। सः रामस्य प्रति तस्य बहु प्रीतिरासीत्। कियत् प्रीतिरासीत्? सर्वप्रियकरस्तस्य रामस्यापि शरीरतः लक्ष्मणो लक्ष्मीसम्पन्नो बहिः प्राण इवापरः। यथा सः रामस्य बहिः प्राणः वा इति इत्येव भाति तत्र। कीदृशं नाम न च तेन विना निद्रां लभते पुरुषोत्तमः। सः पुरुषोत्तमः रामः लक्ष्मणेन विना सः निद्रामपि न प्राप्नोति। अत्र अहं चिन्तयामि किं लक्ष्मणस्य शेषत्वं प्रतिपादितम् इत्यहं चिन्तयामि। लक्ष्मणः शेषस्य अवतारः इति वाल्मीकिः एव कथयति। यद्यपि सः रामस्य विष्णुत्वस्य विषये न तावत् कथयति, तत्र नाम कश्चन भागेषु सः कथयति लक्ष्मणः सः आत्मानं शेषमिति सः जानाति इत्यपि कथयति युद्धकाण्डे। अतः अत्र न च तेन विना निद्रां विष्णुः तु शयनं करोति खलु। अतः अहं चिन्तयामि किमत्र शेषत्वं प्रतिपादितं लक्ष्मणस्य इत्यप्यहं चिन्तयामि। पुनः मृष्टमन्नमुपानीतम् अश्नाति नहितं विना। यद्यपि मृष्टमन्नं तस्य समीपे वयम् आनीमः, तथापि यदि लक्ष्मणः तत्र नास्ति रामः तदपि न स्वीकरोति। अतः नैवेद्यसमये वयं निश्चयेन लक्ष्मणमपि तत्र निवेदयामः इति अहं चिन्तयामि। ते चापि मनुजव्याघ्रा निधिकाध्ययने रताः पितृशुश्रूषणरता धनुर्वेदे च निष्ठिताः। इदानीं 35 श्लोकः एव 18 सर्गे। अथ राजा दशरथस्तेषां तारक्रियां प्रति चिन्तयामास धर्मात्मा सोपाध्यायः सबान्धवः इति। नाम दशमे श्लोके एव रामस्य जननम् अभवत्। अत्र 35 श्लोके सः रामस्य दारक्रियां प्रति चिन्तयति। तावदस्ति 25 श्लोकाः एव तत्र सन्ति रामस्य बाल्यस्य विषये, नाम शिशुत्वस्य विषये। अतः चिन्ता नास्ति तत्र। वयं अग्रे गच्छामः। तत्र यदा दशरथेन रामस्य विवाहस्य विषये सः चिन्तितं, झटिति तत्र प्रविशति विश्वामित्रः। यः यः क्रुद्धऋषिः इति दूर्वासा इति तु न, दूर्वासावत् न, परं सोऽपि क्रुद्धः एव। विश्वामित्रः अपि कश्चित् क्रुद्धः ऋषिः एव। सः तत्र प्रविशति। किमर्थं प्रविशति? सः तत्र आगत्य दशरथ आदावेव सः सर्वं वदति। आमां निश्चयेन अहं धन्योऽस्मि। अद्य मे सफलं जन्म जीवितं च सुजीवितं तस्माद् विप्रेन्द्रं रुद्राक्षं सुप्रभाता निशा मम इति। न जाने अहं मया किं सुकृतं कृतं भवतः दर्शनम् अभवत् इति सः इत्युक्त्वा सः वदति भवान् यत्किमपि आदिशतु अहं कर्तुं प्रभवामि इति सः आदौ एव वचनं ददाति। तदा विश्वामित्रः वदति आमां तत्र अहं यज्ञं कुर्वन् अस्मि। यज्ञे तत्र मारीचसुबाहुर्नाम मारीचसुबाहौ राक्षसौ ते तौ विघ्नं कुरुतः तत्र। अतः कृपया रामं प्रेषयतु। भवतः पुत्रः अस्ति खलु रामः, काकपक्षधरं देवं रामं तत्र प्रेषयतु इति यदा वदति विश्वामित्रः, दशरथः खिन्नः भवति। सः प्रायः मूर्छितः भवति। पुत्रवात्सल्यम् अस्ति खलु। पुनश्च सः प्रायः रामस्य प्रभावेण अनभिज्ञः। तत्र पुत्रत्वेन तस्य किमपि मोहः अस्ति। अतः सः किं वदति? ऊनषोडशवर्षो मे रामो राजीवलोचनः न युद्धयोग्यतामस्य पश्यामि सह राक्षसैः। अत्र ऊनषोडशवर्षो मे रामो राजीवलोचनः इति कथयति। ऊनषोडशवर्षो नाम 16 वर्षात्
न्यूनं तस्य वयः इति न्यूनः तस्य वयः इति तत्र कथनं खलु। यदि वयं पश्यामः तत्र अरण्यकाण्डे मारीचः रावणं वदति ऊनद्वादशवर्षोऽयम् इति वदति सः रामस्य विषये। तत्र तत्र साधुता कथं भवति इति यदि वयं चिन्तयामः अत्र ऊनषोडशवर्षोऽयम् इति यद्यपि ऊनषोडशवर्षो मे रामो राजीवलोचनः इति दशरथः यद्वदति षोडशवर्षः युद्धयोग्यताविषये। यदा वयम् 18 वर्षे एव ड्रैविङ्ग् लैसेन्स् प्राप्नुमः तथैव युद्धयोग्यताया तत्र 16 वर्षाणि अपेक्षितानि इति ज्येष्ठाः वदन्ति। अतः युद्धयोग्यताविषये अत्र दशरथः कथयति अतः ऊनषोडशवर्षो मे रामो राजीवलोचनः इति सः तत्र कथयति। रामस्य वयःविषये अत्र तु वयं न ज्ञास्यामः परम् अरण्यकाण्डे निश्चयेन यदा सीता तत्र रावणं वदति रावणः पृच्छति खलु का त्वम् अत्र किं करोति इति सः अयं ब्राह्मणः यदि अहं न वदामि सः शपति इति रीत्या सः वदति सः किं वदति यदा रामस्य पट्टाभिषेकस्य समयः आसीत् तदा सः 25 वर्षीयः आसीत् इति 25 वर्षीयः आसीत् नाम तस्मात् पूर्वम् उचिता 12 इक्ष्वाकूणां निवेशने इत्यपि सः कथयति नाम 12 यदि वयं तत्र 25तः वयं 12 निष्कासमाः तदा रामः प्रायः 12 वर्षीयः वा 13 वर्षीयः वा आसीत् यदा सः विश्वामित्रेण सह गतवान् तत्र। अस्तु तर्हि तत्र आदौ तु दशरथस्य कष्टमासीत् रामं प्रेषयितुं। तदनन्तरं वसिष्ठेन उक्तं मास्तु तथा भवान् चिन्ता मा करोतु अयं विश्वामित्रः सः समर्थः तस्य समीपे दिव्यास्त्राणि अपि सन्ति अतः रामस्य निश्चयेन लाभमेव भवति इति यदा वदति सः रामं प्रेषयति न च तेन विना निद्रां लभते पुरुषोत्तमः इति न्यायेन लक्ष्मणः अपि रामेण सह गच्छति। यदा ते गच्छन्ति सरयूतटे इदानीं राजपुत्रौ तौ विश्वामित्रेण सह चलित्वा एव पादाभ्यामेव गतः। सरैवाः दक्षिणे तटे तत्र महर्षिः वदति मह्यं बहु रोचते अध्यर्थयोजनं गत्वा सरैवा दक्षिणे तटे रामेति मधुरां वाणीं विश्वामित्रोऽभ्यभाषत इति। रामेति मधुरां वाणीं कस्य अतिशयम् अस्ति कस्य पारवश्यता अस्ति विश्वामित्रः वा वाल्मीकेः वा अस्माकं वा इति अहं न जानामि परं रामेति मधुरां वाणीं विश्वामित्रोऽभ्यभाषत इति अत्र नाम बहुत्र यदि वयं पश्यामः संस्कृतवाङ्मये तथैव रामायणे विशेषतः तत्र सम्बोधनस्य माहात्म्यं वर्तते। सम्बोधनं तु हृद्यं भवति तत्र हृद्यं भवति नाम यदि भवान् कश्चित् सर्गस्य पठनं करोति रामभरतसंवादनं न तु संवादनं रामस्य कथनमेव भरतं प्रति तत्र प्रायः 10 सम्बोधनं भवति भरतस्य कैकेयीसुता राघव इति भरत इति तत्र बहु हृद्यं भवति अतः अहं चिन्तयामि इदानीं पश्यतु यदि प्रत्येकस्य अत्यन्तं प्रियं तेषां नाम एव अतः तन्नाम यदि वयं मधुरभावेन कथयामः तर्हि निश्चयेन तेन सह वा तया सह वा अस्माकं सम्यक् सम्बन्धं भवति इत्यहं विश्वसिमि अतः रामेति मधुरां वाणीं विश्वामित्रोऽभ्यभाषत इति तत्र विश्वामित्रेण तु विश्वामित्रः सः भाग्यवान् यतोहि सः तत्र रामस्य तृणशयने तत्र किं कृतवान् दशरथ नृपसूनु सत्तमाभ्यां तृणशयनेनुचिते सहोषिताभ्यां
कुक्षिकसुतोपचौलुचालिताभ्यां सुखमिव सा विबभौ विभावरी च। अयं राजपुत्रः यः पर्यङ्के शयनं करोति तस्य कृते बहवः सेवकाः भवन्ति। स राजपुत्रः इदानीं वने शयनं करोति, तृणशयने विश्वामित्रेण सह। परं सा विभावरी अत्यन्ता सुखदा आसीत् इति निश्चयेन तत्र अस्ति। यतोहि अपरेऽस्मिन् दिने प्रातः तत्र किम् अभवत्, विश्वामित्रः कथयति रामं प्रति, कौसल्या सुप्रजा राम पूर्वा सन्ध्या प्रवर्तते, उत्तिष्ठ नरशार्दूल कर्तव्यं दैवमान्निकम् इति। यः श्लोकः श्रीवेङ्कटेश्वरस्य सुप्रभाते अपि प्रथमश्लोकरूपेण विराजते तत्र। अतः कौसल्या सुप्रजा राम इति विशेषेण तत्र तस्य सम्बोधनं पुनः अस्ति। ततः तेषां प्रबोधनादनन्तरं, तयोः प्रबोधनादनन्तरं ततः प्रभाते विमले कृतान्धिकमरिन्दमौ विश्वामित्रं पुरस्कृत्य नद्यास्तीरमुपागतौ। अतः अत्र बालकाण्डे वयं मुहुर्मुहुः पश्यामः। तत्र किम् अभवत्, कस्मिन्नपि सायङ्काले ते कुत्रापि वने वा कस्मिन्नपि आश्रमे वा ते तिष्ठन्तः स्म। तत्र पुनः प्रभाते उत्थित्वा तत्र अग्रे गच्छन्ति स्म। अतः भवतः पश्यन्तु तत्र बालकाण्डे बहुषु सर्गेषु प्रभातायां तु शर्वायां कृतपौराणिकक्रियौ इत्येव भवति तत्र तस्य प्रारम्भं। नाम प्रभाते पूर्वाह्निकक्रियायाः तावत् महात्म्यमस्ति इति महर्षिः पुनः पुनः कथयति। अस्माकं प्रातरनुष्ठानं न त्याज्यमेव। अतः ततः प्रभाते विमले कृताह्निकमरिन्दमौ विश्वामित्रं पुरस्कृत्य नद्यास्तीरम् उपागतौ इति। पुनः ते अग्रे गच्छन्ति। अग्रे गत्वा तत्र ताटकावनमासीत्। ताटकायाः वधं करोति रामः। यद्यपि सः आदौ चिन्तयति स्त्रीत्वं तस्य स्त्रीकारणेन सः किञ्चित् शङ्कां करोति, किम् एषा वध्या वा न वा इति। परं विश्वामित्रः सः वदति, तादृशी शङ्का मास्तु, तस्याः वधं करोतु इति सः वदति। तदा ताटकावधं करोति रामः। यदा ताटकायाः वधं भवति तदा इन्द्रः प्रीतः भवति। सः प्रीतो भूत्वा सः कौशिकं विश्वामित्रं वदति, मुने कौशिक तत्रन्ते सेन्द्राः सर्वे मरुद्गणाः कौशिता कर्मणानेन स्नेहं दर्शय राघवे इति वदति सः। राघवे स्नेहं दर्शय। राघवे कथं स्नेहं दर्शय? प्रजापतेर्वृषाश्वस्य पुत्रान् सत्यपराक्रमान् तपोबलभृतो ब्रह्मन् राघवाय निवेदय इति सः वदति। तव समीपे यानि दिव्यास्त्राणि सन्ति कृपया तानि सर्वाणि रामाय ददातु। यतोहि अग्रे तेषाम् आवश्यकता वृक्षं वर्तते इति कारणेन कृपया रामाय ददातु इति तत्र इन्द्रः वदति। स्नेहं दर्शय राघवे इति कथयित्वा सः विश्वामित्रं चोदयति। अस्तु, विश्वामित्रः तु अपरेऽस्मिन् दिने प्रातः एव रामस्य प्रातरनुष्ठानस्य अनन्तरं सः रामाय सर्वान् दिव्यास्त्रान् सः उपदिशति। उपदिशयित्वा सः तत्र रामः किं करोति? रामः वशी अस्ति। सः केवलं दिव्यास्त्राणां ज्ञाने सः सन्तुष्टः नास्ति। सः वस्तुतः मुनिं पृच्छति, हे मुने, कथं दिव्यास्त्राणाम् उपसंहारं भवति? यदि अहं कदापि दिव्यास्त्रम् अहम् उपसंहरितुम् इच्छामि, कथं उपसंहरणं भवति इति तत्र गृहीतास्त्रोऽस्मि भगवन् दुराधर्षसुरैरपि अस्त्राणां त्वहमिच्छामि संहारं मुनिपुङ्गवा इति सः सश्रद्धं सविनयं सः विश्वामित्रं सः प्रार्थयति। तदा विश्वामित्रः वदति, आं निश्चयेन अहम् उपदिशामि इत्युक्त्वा तत्र सः रामं
उपदेशे दिव्यास्त्राणाम् उपसंहारस्य विषये उपदेशं करोति। तदा पाठान्तरे वस्तुतः देवनागर्यां तु नास्ति, परं पाठान्तरे अन्यत्र अस्ति। रामः तान् दिव्यास्त्रान् लक्ष्मणं उपदिशति इत्यपि, लक्ष्मणाय ददाति इत्यपि अस्ति तत्र। तद् भवेदेव। तदनन्तरं यज्ञस्य रक्षणम् अभवत्। मारीच सुबाहौ यदा तौ आगतवन्तौ यज्ञस्य विघ्नाय, तदा रामः सुबाहोः वधं कृतवान्। अपि तस्य मारीचस्य वधं न कृतवान्। सः प्रायः सहस्रयोजनदूरं तां क्षिप्तवान् मानवास्त्रेण। अतः तत्र वस्तुतः रामस्य ज्ञानमासीत्। मम मम यत् अग्रे मया यत् करणीयम् अस्ति तत्र मारीचस्य पात्रमस्ति इति रामः जानाति स्यात्। अतः मारीचस्य वधं न कृतम्। अतः तत्र यज्ञस्य संरक्षणम् अभवत्। यज्ञस्य संरक्षणानन्तरं सः त्वा राक्षसान् सर्वान् यज्ञघ्नान् रघुनन्दनः ऋषिभिः पूजितस्तत्र यथेन्द्रो विजये पुनश्च इन्द्रस्य प्रस्तावः अत्र यथा वृत्रवधे इन्द्रस्य पूजा अभवत् तत्र स्वर्गलोके, तथैव अत्र रामस्य पूजा अभवत् ऋषिभिः इति महर्षिः वदति अत्र। तदनन्तरं प्रायः यत् येन कारणेन अत्र आनीतवन्तौ रामलक्ष्मणौ तत्तु अत्र अभवदेव। परं विश्वामित्रस्य तु कचन अन्या चिन्ता वर्तते तस्य मनसि। अतः सः वदति, आगच्छतु, तत्र गच्छामः, मिथिलां गच्छामः, यत्र कश्चन विशेषः धनुः वर्तते। तद्धनोः धनुषः दर्शने तत्र गच्छामः इति सः अस्तु, मम मम पित्रा उक्तं यत् यत्किमपि महर्षिः वदति तत् भवान् करोतु इति पित्रा उक्तम्। अतः अहम् अनुसरामि भवन्तम् इति रामः उक्त्वा सः विश्वामित्रेण सह गच्छति। तत्र विश्वामित्रगमने तत्र बहवः कथाः भवन्ति। तत्र बह्वीः कथाः भवन्ति तत्र। नाम गङ्गावतरणस्य कथा, रामस्य कौतूहलम् अस्ति तत्र। आम्, इदं किम् इति रामस्य पक्षं तत्र कौतूहलं अस्ति। सः वस्तुतः पृच्छति तत्र। तत्र तदा रामो विश्वामित्रमथा ब्रवीत्, भगवन् श्रोतुमिच्छामि गङ्गां त्रिपथगां नदीं त्रैलोक्यं कथम् आक्रम्य गता नदनदीपतिम् इति सः विश्वामित्रं पृच्छति। मम कौतूहलं वर्तते अस्मिन् विषये। वस्तुतः सः गङ्गां पश्यति। गङ्गां दृष्ट्वा सः पृच्छति, अहम् एषा तु स्वर्गलोके एव प्रवहति स्म। आदौ कथम् अत्र त्रिपथगा अभवत्? कथं मर्त्यलोके अपि प्रवहति, पाताललोके अपि प्रभवति? कथं सा समुद्रं गच्छति, समुद्रं पूरयति इति कृपया वदतु इति तस्य कौतूहलं तत्र। अतः गुरोः समीपे कौतूहलं विनयं तु नितराम् आवश्यकमेव। अतः विश्वामित्रः अपि सोऽपि बहुज्ञः। अतः सः गङ्गावतरणस्य कथां सः श्रावयति। अत्र रामस्य कौतूहलस्य विषये अयोध्याकाण्डे अपि अयं श्लोकः वर्तते। शीलवृद्धैर्ज्ञानवृद्धैर्वयोवृद्धैश्च सज्जनैः कथयन्नास्त वै नित्यम् अस्त्रयोगान्तरेष्वपि इति। यदा रामः अस्त्रशिक्षणं करोति तत्र अन्तरसमये सः किं कालयापनं न करोति, अपि तु सः ज्येष्ठैः सह बुद्धजनैः सह सः सम्भाषणं करोति विषयान् ज्ञातुं। तथा आसीत् रामस्य कौतूहलम्। अतः अस्माकं विषये तत्तु नितरां तत् निश्चयेन अनुसरणीयम् इत्यहं चिन्तयामि। तत्र
गङ्गावतरणस्य प्रसङ्गे आदौ कार्तिकेयजननम् अभवत्, यतोहि गङ्गायाः अत्तिका आसीत् पार्वती। पार्वत्याः परमेश्वरस्य विवाहस्य अनन्तरं कथं कार्तिकेयजननम् अभवदिति 37 सर्गे अस्ति। पुनश्च यत् मया उक्तं, यद्यपि एकैकम् अक्षरं पुंसा महापातकनाशनमस्ति, रामायणे बहुत्र फलश्रुतिः न दृश्यते, परं कार्तिकेयजनने विशेषतः फलश्रुतिः वर्तते। यत् भक्तश्च यः कार्तिकेये काकुत्स्थ भुवि मानवः आयुष्मान् पुत्रपौत्रैश्च स्कन्दसालोक्यतां व्रजेत् इति तत्र फलश्रुतिः कार्तिकेयजनने अस्ति। तथैव तदनन्तरं सगरपुत्राणां विषये षष्टिपुत्रसहस्राणि सगरस्य असं ते सर्वे गच्छन्ति। असमञ्जस्य सुतः नाम सगरस्य पौत्रः अंशुमान् अपि आसीत्। सकरेण कथं वाजिमेधम् आचरितम्, अश्वमेधम् आचरितं, तत्र अश्वः लुप्तः जातः। अश्वस्य शोधने 60 सहस्रपुत्राः ते सर्वे भस्मीभूताः कपिलमहामुनिना। तदा तेषाम् उद्धरणार्थं, तेषां उदकेन तेषां उद्धरणार्थं अंशुमान् सः गङ्गावतरणाय बहु सः तपः कृतवान्, परं सः असमर्थः आसीत् गङ्गावतरणं कारयितुम्। अंशुमतः पुत्रः दिलीपः, सोऽपि असमर्थः आसीत्। दिलीपस्य पुत्रः भगीरथः। भगीरथस्य प्रयत्नेन, भगीरथप्रयत्नेन इदानीं वयं अस्माकं राममन्दिरस्य विषये अपि भगीरथप्रयत्नः इति वक्तुं निश्चयेन प्रभवामः। यद्यपि अत्र एकः भगीरथः नास्ति, पञ्चवर्षेभ्यः भगीरथाः एव आसन्। सर्वे वयं मिलित्वा भगीरथो भूत्वा राममन्दिरस्य अत्र साकारीकृतं कृतवन्तः इति अहं चिन्तयामि। अतः भगीरथप्रयत्नेन सा गङ्गा या स्वर्गे एव तस्य प्रवाहमासीत्, सा भूमिम् अवतीर्य इतः पातालं गत्वा ततः सा समुद्रं गतवती। अतः अत्र गङ्गावतरणे अपि 44 सर्गे तत्र तस्यापि फलश्रुतिः अस्ति। कः फलश्रुतिः नाम, का फलश्रुतिः नाम, धन्यं यशस्य मायुष्यं पुत्र्यं स्वर्ग्यमतीव च यश्रावयन्ति विप्रेषु क्षत्रियेषु इतरेषु च प्रीयन्ते परस्तस्य प्रीयन्ते दैवतानि च इदमाख्यानम् अव्यग्रो गङ्गावतरणं शुभम् यः शृणोति च काकुत्स्थः सर्वान् कामान् अवाप्नुयात् सर्वे पापाः प्रणश्यन्ति आयुः कीर्तिश्च वर्धते इति फलश्रुतिः अस्ति तत्र। वस्तुतः रामायणस्य पठने एव पितरः तृप्यन्ति इति तु पट्टाभिषेकसर्गे फलश्रुतिः वर्तते तत्र। अतः तस्य प्रामाणिकता अपि अस्ति, रामायणस्य पठने पितरः तृप्यन्ति इति। अतः वस्तुतः गते पितृपक्षे, गते अस्मिन्नेव शोभकृन् नाम संवत्सरे एव पितृपक्षे तत्र अयोध्यायां ये हुतात्मनः सन्ति, अयोध्या मन्दिरस्य विषये ये सर्वे तेषां प्राणाः त्यक्तवन्तः, तेषाम् उद्धरणार्थं, तेषाम् आत्मशान्त्यर्थम् अपि नवाः पारायणं सञ्जातम् अयोध्यायामपि। अतः गङ्गावतरणस्य विशेषः फलश्रुतिः पितॄणां तर्पणं तत्र, पुनश्च देवानामपि तर्पणं तत्र। ते अग्रे गच्छन्ति, ततः विश्वामित्रः अग्रे गत्वा वस्तुतः आदौ विश्वामित्रः तस्य वंशस्य माहात्म्यं कथयति, कुशनाभस्य विषये कथयति, पुनश्च तस्य पिता गाधिः कथं सः उत्पन्नः इत्यपि कथयति, परं स्वविषये न तावत् कथयति। यतोहि ते अग्रे गच्छन्ति, गङ्गावतरणं कथां श्रुत्वा ते अग्रे गच्छन्ति। अग्रे गत्वा तत्र गौतमस्य आश्रमं भवति मिथिलायाः समीपे। तत्र रामः पृच्छति कस्य आश्रमः अयम् इति सः पृच्छति।
आम्, अत्र गौतमस्य आश्रमः वस्तुतः अन्तः गच्छामः, भवतः किमपि अत्र कार्यं वर्तते इत्युक्त्वा सः यदा तत्र अन्तः गच्छति, सा हि गौतमवाक्येन दुर्निरीक्ष्या बभूवः। सा अहल्या गौतमस्य वाक्येन सा शप्तः आसीत् गौतमेन, सा दुर्निरीक्ष्या आसीत्। अतः त्रयाणामपि लोकानां यावत् रामस्य दर्शनं, यावत्पर्यन्तं रामस्य दर्शनं न भवति तं दुर्निरीक्ष्या भवति इति गौतमेन शप्ता आसीत् सः। अतः तत्र रामस्य गमने अहल्यायाः उद्धरणम् अभवत्। ततः ते अग्रे गच्छन्ति। अग्रे गत्वा मिथिलां प्रविशन्ति। जनकः पश्यति स्वजामातरौ, भविष्यज्जामातरौ रामलक्ष्मणौ पश्यति। तां दृष्ट्वा सः पृच्छति विश्वामित्रम्, इमौ कुमारौ भद्रन्ते देवतुल्यपराक्रमौ गजसिंहगतिवीरौ शार्दूलवृषभोपमौ पद्मपत्रविशालाक्षौ खड्गतूणी धनुर्धरौ अश्विनाविव रूपेण समुपस्थितयौवनौ चतुर्थयैव गां प्राप्तौ देवलोकादिवामरौ कथं पद्भ्यामिह प्राप्तौ किमर्थं कस्य वा मुने रायुधधरौ वीरौ कस्य पुत्रौ महामुने क्षयन्ताविमं देशं चन्द्रसूर्याविवाम्बरं परस्परस्य सदृशौ प्रमाणैङ्गितचेष्टितौ चेष्टितैः काकपक्षधरौ वीरौ श्रोतुमिच्छामि तत्त्वतः। अत्र काकपक्षधरः रामः नाम तस्य आम्, केशानां काकपक्षाणि तत्र तेलुगुभाषायां जुलपालु इति वदन्ति। वस्तुतः रामस्य काकपक्षाणि आसम् इति वयं अत्र जानीमः। वस्तुतः कस्मिन् काण्डे कीदृशः रामः ध्यातव्यः इत्यपि श्लोकाः वर्तन्ते। दक्षिणामूर्तिना उक्तं बालकाण्डस्य काकपक्षधरं देवं वनमाला विराजितं श्रीरामं बालकं ध्यायेत् बालकाण्डे मुनीश्वर, तादृशः रामः ध्यातव्यः बालकाण्डे इति कथनमस्ति। अतः अत्र काकपक्षधरौ वीरौ श्रोतुमिच्छामि तत्त्वतः इति जनकः पृच्छति। तदा विश्वामित्रः वदति, आमाम्, एतौ दशरथस्य पुत्रौ तत्र आगत्य मम यज्ञस्य संरक्षणं कृतवन्तौ। ततः वयम् अहल्यां तत्र गौतमस्य आश्रमं गत्वा अहल्योद्धरणं कृत्वा तत्र आगता वयम् इति विश्वामित्रः कथयति। तत् श्रुत्वा जनकस्य मन्त्रिः आसीत् शतानन्दः। शतानन्दः गौतमस्य गौतमयोः पुत्रः सः। सः शतानन्दः, सः महान् तस्य महान् प्रमोदः जातः तत् श्रुत्वा यत् अहल्याश्रमं रामः गतवान् इति। सः ज्ञातवान् यत् यदि रामः तत्र गच्छति तस्य मातुः उद्धरणं भवति इति सः ज्ञातवान्। सः झटिति नाम तत्र बहु उत्साहेन सः पृच्छति, अपि ते मुनिशार्दूल मम माता यशस्विनी दर्शिता राजपुत्राय तपोदीर्घमुपागता, अपि रामे महातेजा मम माता यशस्विनी वन्यैरुपाहरत् पूजां पूजार्हे सर्वदेहिनाम्, अपि रामाय कथितं यथावृत्तं पुरातनं मम मातुर्महातेजो दैवेन दुरनुष्ठितम् इति अपि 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 सः अपि इति शब्देन सः प्रारभयित्वा तत्र श्लोकचतुष्टयं वा श्लोकपञ्चकं वा वदति। तस्मात् तत्र शतानन्दस्य कीदृशः तस्य उत्कण्ठा आसीत् तस्य विषये तत् वयं निश्चयेन ज्ञातुं शक्नुमः। तत्र विश्वामित्रः वदति, अतिक्रान्तं मुनिश्रेष्ठ, हे मुनिश्रेष्ठ, मया किमपि न त्यक्तं, यत् कर्तव्यं मया कर्तव्यमासीत् तत् मया कृतं। सङ्गता मुनिना पत्नी भार्गवेणेव रेणुका, यथा रेणुका जमदग्नयोः सङ्गमम् अभवत् तथैव अहल्या गौतमयोः अपि सङ्गमम् अभवत् इति सः वदति। तदा भृशं सः आनन्दितः भवति शतानन्दः। यद्मया उक्तं पूर्वं यत् विश्वामित्रः स्वकथां न कथयति, सः कथं ब्रह्मर्षिः अभवत्, सः केवलं कथयति अहं गाधेः पुत्रः अस्मि। नाम गाधिः तु राजा, अतः सः राजानः पुत्रः, अतः सोऽपि राजा एव। परं कथं स राजा विश्वामित्रः इदानीं ब्रह्मर्षि विश्वामित्रः अभवत्, तस्य विषये विश्वामित्रः न कथयति।
यतोहि तस्य विषये कथनमासीत् शतानन्दस्य तत् कथनमासीत्। अतः अत्र शतानन्दः प्रायः 15 सर्गाः स्वीकृत्य सः विश्वामित्रः कथं ब्रह्मर्षित्वं विश्वामित्रेण प्राप्तम् इति सः वदति। आदौ सः राजा भूत्वा पृथिवीम् अटति स्म। एकस्मिन् समये सः चतुरङ्गबलेन सह तत्र वसिष्ठस्य आश्रमे गतवान्। तत्र वृषं तस्य आतिथ्यं स्वीकृत्य कामधेनुं सः सः नेतुम् इष्टवान्, परं वसिष्ठेन निराकृतम्। अतः सः युद्धं कृतवान्। युद्धे सः पराजयं प्राप्तवान्। पराजयं प्राप्त्वा सः पुनः गत्वा परमेश्वरस्य कृते सः तपः कृतवान्। तपः कृत्वा दिव्यास्त्राणि प्राप्तवान्। दिव्यास्त्राणां सः पुनः युद्धाय आगतवान् अत्र वसिष्ठस्य आश्रमे। परम् एकेन ब्रह्मदण्डेन वसिष्ठेन सर्वं ग्रसितं। सर्वाणि दिव्यास्त्राणि ग्रसितानि। अतः सः चिन्तयति दिग्बलं क्षत्रियबलं ब्रह्म तेजोबलं बलम् इति सः चिन्तयति खलु। परं ततः प्रारभ्य विश्वामित्रः तपः कर्तुं प्रभवति। सः तपः कर्तुं गच्छति, सर्वासु दिशासु गच्छति तपः कर्तुम्। आदौ सः वस्तुतः अहं चिन्तयामि दिव्यास्त्राणि विश्वामित्राय कदापि विश्वामित्रेण तेन उपयोगं न कृतं। वस्तुतः रामस्य कृते एव सः दिव्यास्त्राणां सम्पादनं कृतम् इति अहं चिन्तयामि। आदौ सः राजर्षिः भवति। यदा सः राजर्षिः भवति बहु सहस्रवर्षाणि तपः कृत्वा, तदा त्रिशङ्कुः आगच्छति। त्रिशङ्कुः आगत्य अहं सशरीरं स्वर्गं गन्तुमिच्छामि इत्युक्त्वा सः तत्र किञ्चित् तपोभङ्गः भवति। व्ययः भवति। तपसः व्ययः भवति। पुनः सः त्रिशङ्कुं तत्र त्रिशङ्कुस्वर्गं निर्माय पुनः सः गच्छति। सः ऋषिः भवति। तदा शुनश्शेपस्य आख्यानं भवति। तदा सः पुनः शुनश्शेपस्य उद्धरणानन्तरं पुनः तपः करोति। तदा मेनका आयाति। तत्र तस्य किञ्चित् गृहस्थाश्रममपि भवति विश्वामित्रस्य प्रायः 10 वर्षाणि। तदा सा पुनः मेनकां त्यक्त्वा सः पुनः तपः कृत्वा महर्षिः भवति। पुनः तपः कृत्वा इन्द्रियनिग्रही भवति। तदा रम्भा आगच्छति। सः तद् ज्ञात्वा रम्भां शापयति। पुनः चिन्तयति अहं क्रोधं न जितवान् इति चिन्तयित्वा पुनः सः मूको भूत्वा सः पुनः घोरतपः करोति। अन्ते सः ब्रह्मर्षिः भवति। अतः विश्वामित्रस्य तपोनिष्ठा तु तत्र नितराम् अनुसरणीयः। यान्यपि विघ्नानि भवन्तु तत्र तान् सर्वान् अधिकृत्य कथं लक्ष्यः प्राप्तव्यः इति विश्वामित्रः अस्मान् बोधयति निश्चयेन। तत्र विश्वामित्रस्य एतां कथां तु शतानन्दः वदति। तत्र सभायां सः वदति, जनकः अपि अस्ति। तदा जनकः वदति, अहमां तृप्तिराश्चर्यभूतानां कथानां नास्ति मे विभो। सा विश्वामित्रं प्रति वदति, भवतः कथासु मम तृप्तिः कदापि न भवति। परं कर्मकालो मुनिश्रेष्ठ लभते रविमण्डलं। रविमण्डलं लभते नाम सायङ्कालम् अस्ति इदानीं। आङ्ग्लभाषायां लेन्थनिङ्ग् आफ् दि शाडोस् इति कथयन्ति। कर्मकालो मुनिश्रेष्ठ। यदा सायङ्कालः भवति तदा तु कर्मकालः नाम अनुष्ठानस्य कालः। अतः द्रष्टुकामौ धनुश्रेष्ठं यत् त्वयि तिष्ठति इति नाम कर्मकालो मुनिश्रेष्ठ लभते रविमण्डलं। नाम इदानीं गन्तव्यः अस्ति। यद्यपि भवतः कथासु कदापि तृप्तिः न भवति, मम अनुष्ठानः कर्तव्यः एव। अतः अहं गच्छामि, श्वः प्रभाते मिलामः इति उक्त्वा सः गच्छति ततः। अत्रापि वयं अस्माकं स्व अनुष्ठानस्य किं महत्यं किं महत्यम् इति वयं ज्ञातुं शक्नुमः।
तदा अपरे दिने ते जनकस्य सभायां गच्छन्ति। तत्र गत्वा विश्वामित्रः वदति, पुत्रौ दशरथस्य मौ क्षत्रियौ लोकविश्रुतौ द्रष्टुकामौ धनुश्रेष्ठं यदेतत् त्वयि तिष्ठति इति सः जनकं पृच्छति। तथा तत्र सः धनुः, शिवधनुः तु तस्य भारः नितराम् अधिकः। कथं कियदधिकः नाम नृणां शतानि 50 व्यायतानां महात्मनां मञ्जूषाम् अष्टचक्रान्तां समूहुस्ते कथञ्चन। तत्र 5,000 नृणां द्वारा तस्य तोलनम् अभवत्। मञ्जूषायाम् अष्टचक्रिकायां मञ्जूषायां तत्र स्थापनं कृत्वा सः धनुः तत्र ते आनीतवन्तः। अतः तत्र जनकः वदति, नैतत् सुरगणाः सर्वे नासुरा न च राक्षसाः गन्धर्व यक्षप्रवरा सकिन्नर महोरगाः। न असुराः न असुरगणाः न राक्षसाः न सुरगणाः न गन्धर्वाः न यक्षाः न किन्नराः न महोरगाः केऽपि अस्य धनुः तोलने वा प्रपूरणे वा ते असमर्थाः। क्व गतिर्मानुषाणां च धनुषोऽस्य प्रपूरणे इति। तथा तदा यदि ते बलवन्तः, मनुष्येभ्यः बलवन्तः, यदि ते मनुष्येभ्यः बलवन्तः, ते एतस्य तोलने एव अशक्तः, क्व गतिः मानुषाणां क्व गतिः इति सः किञ्चित् हेलना भवेत् तत्र। परं तस्य अविश्वासः तु निश्चयेन आसीत्। आरोपणे समायोगे वेपने तोलनेऽपि वा इति सः तत्र पृच्छति। विश्वामित्रः वदति, आं भवतु नाम, इदानीं तु धनुः अत्र अस्ति। सः पश्यति, सः वदति, विश्वामित्रस्तु धर्मात्मा श्रुत्वा जनकभाषितं तत् रामधनुः पश्य इति राघवम् अब्रवीत्। गायत्री रामायणस्य द्वितीयश्लोकः अयं। विश्वामित्रस्तु धर्मात्मा तत्सवितुर् वि इति बीजाक्षरेण प्रारब्धमस्ति। विश्वामित्रस्तु धर्मात्मा श्रुत्वा जनकभाषितं वत्सराम धनुः पश्य राघवम् अब्रवीत् इति। स वत्सराम धनुः पश्य इति सः अदिशत्। तदा रामः किं करोति, आरोपयित्वा धर्मात्मा पूरयामास तद्धनुः तद्बन्धधनुर्मध्ये नरश्रेष्ठो महायशाः मम सत्या प्रतिज्ञा च वीर्यशुल्केति कौशिका सीताप्राणैर्बहुमता देया रामाय मे सुता इति जनकः घोषणां करोति यत् धनुः भग्नः रामेण, अतः सीता तु देया एव। अतः तदा रामः तत्र न स्वीकरोति। मास्तु, मम पितुः कः छन्दः इति अहं ज्ञातुमिच्छामि इति सः वदति। परम् अत्र बालकाण्डे तत् विषये न भवति। यदा सीता तत्र अनसूया उपाख्यानं भवति, तत्र सीता अनसूयां वदति, दीयमानान् न तु तदा प्रतिजग्राह राघवः। स राघवः न प्रतिजग्राह। किमर्थम्? अविज्ञाय पितुश्चन्दा मयोध्याधिपतेः प्रभोः इति सा वदति तत्र। अतः रामः झटिति न स्वीकरोति। यद्यपि सा सीता लोकसुन्दरी आसीत्, सः राजपुत्रः, सः झटिति स्वीकर्तुमपि शक्नोति। सः सीतां नेतुं गन्तुमर्हति अयोध्यां, तत्र तस्य स्वागतमेव भवति। परं सः पितुश्छन्दः ज्ञातुं सः न स्वीकृतवान्। न स्वीकृत्य पुनः दशरथस्य तत्र आमन्त्रणं भवति। तत्र दशरथस्य आमन्त्रणे वसिष्ठेन सह, ऋषिभिः सह, अमात्यैः सह, प्रजाभ्यः सह आगच्छति। तत्र आगत्य तत्र आदौ वसिष्ठः इक्ष्वाकुकुलस्य महत्यं, तत्र कथं आदिवंशविशुद्धानां राज्ञां परमधर्मिणाम् इति सः इक्ष्वाकुणां विषये कथयति। अत्र वयं कालिदासं स्मर्तुमर्हामः। सोऽहम् आजन्मशुद्धानाम् इति वदति खलु। आदिवंशविशुद्धानां राज्ञां परमधर्मिणाम् इक्ष्वाकुकुलजातानां वीराणां सत्यवादिनां रामलक्ष्मणयोरर्थे त्वत्सुते वरये नृपा सदृशाभ्यां श्रेष्ठ सदृशे दातुमर्हसि इति। अतः एतौ रामलक्ष्मणौ आदिवंशविशुद्धौ, तेषां ते कुलीनौ। अतः तेषां तयोः
तव पुत्रीभ्यां सह तयोः विवाहं भवतु इति वसिष्ठः तत्र प्रतिपादयति। वस्तुतः अयं वंश विवरः तत्र यत् दास्यन्ति विवाहेषु इदानीमपि प्रचलति, प्रवरः इति कथ्यते तत्। तदा जनकः एव स्वयम् आगत्य तत्र स्ववंशस्य कथनं करोति, कथं जनकस्य जनकानां वंशः कथम् इति सः अपि तत्र प्रतिपादयति। तर्हि तदपि श्रुत्वा विश्वामित्रः किं वदति, अत्र रामलक्ष्मणस्य विवाहः इदानीं निश्चितः, तत्र भरतशत्रुघ्नौ अपि नास्तां खलु, अतः विश्वामित्रः वदति, अचिन्त्यानि अप्रमेयानि कुलानि नरपुङ्गवा, इक्ष्वाकूणां विदेहानां नैषां तुल्योऽस्ति कश्चन, सदृशो धर्मसम्बन्धः सदृशो रूपसम्पदा, रामलक्ष्मणयो राजन् सीता चोर्मिलया सह इति उक्त्वा सः वदति, वक्तव्यं च नरश्रेष्ठ श्रूयतां वचनं मम, भ्राता यवीयान् धर्मज्ञ एष राजा कुशध्वजः। तत्र जनकस्य अनुजः आसीत् कुशध्वजः, तस्यापि पुत्रीद्वयं। भरतस्य कुमारस्य शत्रुघ्नस्य च धीमतः वरयामस्तुते राजन् तयोरर्थे महात्मनोः, एवं भवतु भद्रं वः कुशध्वजसुते इमे पत्यौ भजेतां सहितौ शत्रुघ्न भरतावुभौ इति सः विश्वामित्रः तत्र विवाहकर्ता। वस्तुतः सः अस्मिन् विवाहे स एव ज्येष्ठः अस्य, अतः तत्र रामजननसर्गे यदासीत्, यदा दशरथेन चिन्तितं सः पुत्राणां दारक्रिया प्रति चिन्तयति इति यदा उक्तं, झटिति विश्वामित्रः प्रवेशः अभवत्। अतः अत्र विश्वामित्रस्य सम्पूर्णं तस्य पात्रं सम्पूर्णता प्राप्तम् अत्र। अतः सः नाम ओम् इति वदति, बहु आनन्देन ओम् इति वदति दशरथः, जनकः, तस्य विवाहः तद्भवति। तत्र ततो राजा विदेहानां अतः तत्र दशरथः ततः गत्वा निलयं राजा श्राद्धं कृत्वा विधानतः प्रभाते काल्यमुत्थाय चक्रे गोदानमुत्तमम् इति सः गोदानादिकं कृत्वा सः श्राद्धमपि कृत्वा तत्र सः विवाहाय सज्जः आसीत्। तत्र श्राद्धं किमर्थम् इति केचन चिन्तयेयुः, परं तादृशी चिन्ता मास्तु। अतः यतोहि अस्माकं पूर्वजानां पूजा तु सदा करणीया एव, अतः तत्र श्राद्धस्य अनुष्ठानस्य भिन्नता भवति, परं तेषां संस्मरणं निश्चयेन भवति। विवाहस्य पूर्वमपि मङ्गलकार्यस्य पूर्वमपि तथैव भवति एव। अतः तत्र ते सर्वे विवाहाय आगतवन्तः। तत्र ततो राजा विदेहानां वसिष्ठमिदमब्रवीत्, कारयस्व ऋषे सर्वं ऋषिभिः सह धार्मिका इति, रामस्य लोकरामस्य क्रियां वैवाहिकीं विभो, ततः सीतां समानीय सर्वाभरणभूषितां समक्षमग्ने संस्थाप्य राघवाभिमुखे तदा इति सीताम् आनयित्वा तत्र राघवस्य अभिमुखे तत्र स्थापयित्वा अब्रवीत् जनको राजा कौसल्यानन्दवर्धनं, जनकः कौसल्यानन्दवर्धनं रामं सः अवदत्। किम् अभवत्, इयं सीता मम सुता सह धर्मचरी भव, प्रतिच्छचैनां भद्रन्ते पाणिं गृह्णीष्व पाणिना, पतिव्रता महाभागा छायेवानुगता सदा इत्युक्त्वा प्राक्षिपद्राजा मन्त्रपूतं जलं तदा। एतत्तु मन्त्रपूतमेव श्लोकद्वयं। सः इयं सीता मम सुता, सः छाया इव भवतः अनुगमनं करोति इति सः उक्त्वा मन्त्रपूतं जलं तयोः उपरि सः सिञ्चितवान्। तत्र तथैव लक्ष्मणस्य ऊर्मिळया सह, भरतस्य माण्डव्या सह, शत्रुघ्नस्य श्रुतकीर्त्या सह स एव रीत्या एकस्मिन्नेव मुहूर्ते सर्वेषां तत्र विवाहः सञ्जातः। तदा विश्वामित्रः आम् मम कार्यं सञ्जातम् इत्युक्त्वा तथ रात्र्यां व्यतीतायां विश्वामित्रो महामुनिः अपृष्ट्वा तौ च राजानौ जगामोत्तरपर्वतं, सः उत्तरपर्वतं गतवान् तपसः।
आशीर्भिः पूरयित्वा च कुमारांश्च स राघवान्। सः सर्वेभ्यः आशीर्वादान् दत्त्वा सः ततः गतवान्। तेषां तदा निर्गमनं अयोध्यां प्रति पुनरागमनं भवति। मार्गे विश्वामित्रस्य दर्शनं भवति। विश्वामित्रः तु सः वैष्णवधनुम् आनयित्वा सः रामं सः चोदयति। भवान् तु शिवधनुः शिवधनुषः समानसारं इदं वैष्णवधनुः एतस्यापि पूरणं करोतु। यदि भवान् पूरणं कर्तुं शक्नोति अहं द्वन्द्वयुद्धं प्रदास्यामि इति वदति। रामः झटिति स्वीकृत्य तस्य पूरणमपि करोति। इदानीं द्वन्द्वयुद्धाय अहं तु मारितुं न शक्नोमि, यतोहि भवान् ब्राह्मणः अस्ति। मम गुरुः विश्वामित्रस्य भवान् प्रीतिपात्रः अपि। अतः अहं यतोहि भवान् ब्राह्मणः अहं तु हन्तुं न शक्नोमि इति सः वदति। तत्र बहुत्र दृश्यते खलु रामः ब्राह्मणानाम् उपासकः इति। तदेव अहं वदामि इंटर्नल कंसिस्टेंसी इति। यतोहि सः परशुरामः अपि ब्राह्मणः, सोऽपि उन्नतः। अतः सः तस्य वधम् अकृत्वा वस्तुतः तान् ततः महेन्द्रपर्वतं प्रति प्रेषयति। वस्तुतः विश्वामित्रं परशुरामं दृष्ट्वा दशरथस्य तु मूर्छा भवति। आदौ सः वदति कृपया मा करोतु, भवान् पुनः क्षत्रियवधाय आगतवान् वा किम् इति उक्त्वा सः प्रार्थनां करोति। परं तत्र परशुरामः किमपि न शृणोति। सः रामं प्रति एव वदति। सः दशरथं तु तस्य गणनामपि न करोति तत्र। तत्र दशरथः मूर्छितवान् आसीत्। अतः भार्गवरामस्य पराजयस्य अनन्तरं पुनः रामः तत्र गत्वा सः पितरं वदति, जामदग्न्यो गतो रामः प्रयातु चतुरङ्गिणी अयोध्याभिमुखी सेना त्वया नाथेन पालिता इति। सः रामः तस्य पिता मूर्छितः भयेन, भीत्या सह मूर्छितः। परं सोऽपि वक्तुं शक्नोति चतुरङ्गबलम्, आगच्छतु गच्छामः इदानीम् अयोध्या, न तथा न वदति। सः गत्वा सविनयं पितरम् एव सः प्रार्थयति, जामदग्न्यः गतः, हे पितः जामदग्न्यः गतः, इदानीं वयम् अग्रे गन्तुं प्रभवामः। कृपया चतुरङ्गबलं भवान् आज्ञापयतु, अयोध्यां प्रति गच्छामः इति आज्ञापयतु इति सः वदति। ततः ते सर्वे तत्र गच्छन्ति अयोध्यां गत्वा। ततः वस्तुतः अहं चिन्तयामि राजकुलेषु तत्र स्त्रियः नागच्छन्ति विवाहेषु इति चिन्तयामि। यतोहि बहुवारं पठित्वापि तत्र न भाति यत् कौसल्या सुमित्रा कैकेय्याः तेषामपि तत्र तेपि आसं तत्र इति न भाति। अतः अहः अपि आसं तत्र इति न भाति। अतः अहं चिन्तयामि ते तु तत्र अयोध्यामेव तेषां स्वागतं कृतवन्तः इति। अनन्तसजनो राजा गृहे कामैः सुपूजितः, कौसल्या च सुमित्रा च कैकेयी च सुमध्यमा, वधुप्रतिग्रहे युक्ता याश्चान्या राजयोषितः। तदनन्तरं तत्र भरतः केकयदेशं गच्छति मातुलेन सह। युधाजिता सह मातुलेन सह। यथा लक्ष्मणः रामं प्रति भक्तिं दर्शयति, तथैव शत्रुघ्नः भरतं प्रति भक्तिं दर्शयति। अतः शत्रुघ्नः अपि गतवान् भरतेन सह। इदानीम् अत्र रामलक्ष्मणौ तेषां तयोः भार्यया सह ते तत्र आसं, भार्याभ्यां सह। अत्र रामः किं कृतवान्, लक्ष्मणस्य सहायेन पितुराज्ञां पुरस्कृत्य पौरकार्याणि सर्वशः चकार रामो धर्मात्मा प्रियाणि च हितानि च इति। तत्र रामः सः पितुराज्ञां पुरस्कृत्य, नाम प्राक्सी रूलिंग इति वदन्ति, सः पितातः कथं राज्यं करणीयं, कथं शासनं करणीयम् इति सर्वं ज्ञात्वा सः अपि पितुः साहाय्यं
कृतवान् राज्यपालने इति अहं चिन्तयामि तत्रैव रामस्य बहु लोकप्रियता जाता इति अहं चिन्तयामि सः यत् तत्र तस्मिन् समये एव मातृभ्यो मातृकार्याणि कृत्वा प्रमयन्त्रितः गुरूणां गुरुकार्याणि काले काले नोपेक्षत एवं दशरथः प्रीतो ब्राह्मणान् नैगमास्तथा रामस्य शीलवृत्तेन सर्वे विषयवासिनः तेषाम् अपि लोके रामः सत्यपराक्रमः स्वयंभूरिव भूतानां बभूव गुणवत्तरः तत्र अतः रामः यथा स्वयंभूः ब्रह्मा यथा लोकप्रियः यतोहि सः अस्माकं पितामहः अतः लोकप्रियः तथैव रामः अपि लोकप्रियः अभवत् न केवलं तथा इदानीमपि सः लोकप्रियः एव यथा जनकेन उक्तं छायेवानुगता सदा इति पतिव्रता महाभागा छायेवानुगता सदा इत्युक्त्वा न न न तथैव सीता सदा रामस्य अनुकरणं करोति स्म तत्र तदनन्तरं तेषां तत्र तु रामस्य तेषाम् अतियशा स्वयंभूरिव भूतानां बभूव गुणवत्तरः रामश्च सीतया सार्धं विजहार बहून् ऋतून् मनस्वी तद्गतमनास्तस्या हृदि समर्पितः प्रिया तु सीता रामस्य तारा पितृकृता इति तस्य सीतारामयोः कथम् अन्योन्यता जाता इति तत्र बहु उत्तमः श्लोकः कदापि पठने हृदि स्पर्श हृदयं स्पर्श हृदयस्पर्शी श्लोकः इदानीम् इदं गुणात् रूपगुणाच्चापि प्रीतिर्भूयोऽभिवर्धते तस्याश्च भर्ताद्विगुणं हृदये परिवर्तते अंतर्गतमपि व्यक्तमाख्याति हृदयं कृता तस्य भूयो विशेषेण मैथिली जनकात्मजा अत्र अंतर्गतमपि व्यक्तमाख्याति हृदयं कृता किमर्थं वयं सीतारामयोः अन्योन्य दाम्पत्यस्य मुहुर्मुहुः प्रस्तावनं कुर्मः इत्युक्ते अंतर्गतमपि व्यक्तम् आख्याति हृदयं हृदा रामस्य मनसि किमस्ति सीता जानाति स्म सीतायाः मनसि किमस्ति रामः जानाति स्म तथा तेषां तयोः अन्योन्यता आसीत् अतः तत्र नाम विजहार बहून् ऋतून् यद्यपि अत्र अस्ति अत्र कियत् कालः इति नास्ति परं तत्र यदि वयं पुनः गच्छामः अरण्यकाण्डे सीता निश्चयेन वदति उषित्वा 12 समा इक्ष्वाकूनां निवेशने भुञ्जानां मानुषान् भोगान् सर्वकामप्रवर्तिनी इति सा वदति अतः 12 समाः नाम 12 वर्षाः अत्र इक्ष्वाकूणां निवेशने तेषां तयोः तत्र किं राज्यशासनमपि अभवत् भ्रमणमपि अभवत् पठनमपि अभवत् सर्वं तत्र सञ्जातं सीतारामयोः तत्र एव अन्योन्यता जाता इति उक्त्वा अत्र बालकाण्डं समाप्यते दयासराजर्षिसुतोऽभिकामया समयेवान् उत्तमराजकन्यया अतीव राम शुशुभे मुतान्वितो विभुश्रिया विष्णुरिवामरेश्वरः यथा विष्णुः लक्ष्म्या सह विलसति वैकुण्ठे तथैव रामः अपि सीतया सह अयोध्यायां विलसति इति उक्त्वा महर्षिः बालकाण्डस्य अत्र समापनं करोति वयमपि अत्र बालकाण्डस्य समापनं कृत्वा बालकाण्डं तु नितरां बहु मङ्गलमयं काण्डम् अत्र कुत्रापि शोको न वर्तते सर्वत्र अत्र शोभनमेव सुन्दरमेव मङ्गलमेव अतः बालकाण्डस्य एव वयं मुहुर्मुहुः पठनं कर्तुं शक्नुमः तत्र काकपक्षधरं देवं वनमाला विराजितं श्रीरामं बालकं ध्याये बालकाण्डे मुनीश्वर इति यत् दक्षिणामूर्तेः वचनम् अस्ति तस्य पालनं कर्तुं शक्नुमः वयं पुनः पुनः रामस्य यद्यपि वाल्मीकिना न तावत् रामस्य बालत्वं प्रस्तावितवान् इदानीं तु अयोध्यायां रामलल्ला विराजते बालरामः तत्र विराजते वयं तस्य बालरामस्य ध्याने वयं निश्चयेन बालरामः कीदृशः आसीत्
तस्याः तस्य लीलानां विषये अपि वयं तत्र ध्याने एव वयं तत्सर्वं ज्ञातुं शक्नुमः इत्युक्त्वा अस्मिन् शुभसन्दर्भे अस्मिन् सङ्क्रान्तिमहोत्सवे उत्तरायणपुण्यकाले राम रामजन्मभूम्यां श्रीराममन्दिरस्य दिव्यभव्यमन्दिरे पुनः वयं रामस्य दर्शनं कर्तुं प्रभवामः, वयं नितरां भाग्यवन्तः इति अहं पुनरेकवारं व्याहर्तुम् इच्छामि। तदुक्त्वा अहं विरमामि इदानीं। हरिः ओम्, पुनः पुनः शुभाशयाः। जय श्रीराम, जय श्री